ओम अस्य श्री चंडी कवचस्य ब्रह्मा ऋषि अनुष्टुप छंदः चामुंडा देवता अंगन्यासोक्तमातरो बीजं दिग्बंध देवतास्तत्वं श्री जगदम्बा प्रीत्यर्थे सप्तशती पाठांगत्वेन पाठे विनियोगः जपे विनियोगः। ओम नमः सन्निकाये मार्कंडे उवाच यद्गुह्यं परमं लोके सर्वरक्षाकरं नृणां यन्न कस्यचिदाख्यातं तन्मे ब्रूहि पितामह। ब्रह्म उवाच अस्ति गुह्यतमं विप्र सर्वभूतोपकारकं देव्यास्तु कवचं पुण्यं तच्छृणुस्व महामुने। प्रथमं शैलपुत्री च द्वितीयं ब्रह्मचारिणी तृतीयं चन्द्रघण्टेति कुष्माण्डेति चतुर्थकं पंचमं स्कन्दमातेति षष्ठं कात्यायनीति च सप्तमं कालरात्रेति महागौरीति चाष्टमं नवमं सिद्धिदात्री च नवदुर्गाः प्रकीर्तितः। उक्तान्येतानि नामानि ब्रह्मणैव महात्मना अग्निना दह्यमानस्तु शत्रुमध्ये गतोरणे भीषमे दुर्गमे चैव भयार्ता शरणं गतः न तेषां जायते किञ्चित् दशुभं रणसङ्कटे नापदं तस्य पश्यामि शोकदुःखभयं नहि यैस्तु भक्त्या स्मृता नूनं तेषां वृद्धि प्रजायते ये त्वां स्मरन्ति देवेशि रक्षसे तान्न संशय। प्रेत संस्थातु चामुंडा वाराही महिषासन ऐन्द्री गज समारूढ़ा वैष्णवी गरुड़ासन माहेश्वरी वृषारूढ़ा कौमारी सिखिवाहना लक्ष्मी पद्मसना देवी पद्महस्ता हरिप्रिया श्वेतरूपधरा देवी ईश्वरी वृषवाहना ब्राह्मी हंस समारूढ़ा सर्वाभरणभूषिता इत्येता मातरा सर्वयोग समन्वितः नानाभरण शोभाढ्या नानारत्नोपशोभिता दृश्यन्ते रथमारूढ़ा देव्य क्रोध समाकुलाः शंखं चक्रं गदां शक्तिं अलं च मुसलायुधं खेटकं तोमरं चैव परशुं पाशमेव च कुन्तायुधं त्रिशूलं च सारंगमायुधमुत्तमं दैत्यानां देहनाशाय भक्तानामभयाय च धारयन्त्यायुधानित्थं देवानां च हिताय वै। नमस्तेस्तु महारौद्रे महाघोर पराक्रमे महाबले महोत्साये महाभय विनाशिनी त्रायि मां देवी दुष्प्रेक्षे शत्रूणां भयवर्धिनी प्राच्यां रक्षतु मामेन्द्रे अग्न्याम् अग्निदेवता दक्षिणे वतु वाराहि नैऋत्यां खड्गधारिणी प्रतीच्यां वारुणी रक्षेत् वायव्यां मृगवाहिनी उदीच्यां पातु कौमारी ऐशान्यां शूलधारिणी ऊर्ध्वं ब्रह्माणि मे रक्षेत् ददस्तात् वैष्णवी तथा एवं दश दिशो रक्षेत् चामुण्डा सबवाहना जया मे चाग्रता पातु विजया पातु पृष्ठतः अजिता वाम पार्श्वे तु दक्षिणे च पराजिता शिखामुद्योतिनी रक्षेत् उमा मूर्ध्नि व्यवस्थिता मालाधरी ललाटे च भुरो रक्षेत् यशस्विनी त्रिनेत्रा च भुरोर्मध्ये यमघण्टा च नासिके शंखिनी चक्षुषोर्मध्ये श्रोत्रयोर्द्वारवासिनी कपोलो कालिका रक्षेत् कर्णमूले तु शांकरी नासिकायां सुगंधा च उत्तरोष्ठे च चर्चिका अधरे चामृतकला जिह्वायां च सरस्वती दन्तान् रक्षतु कौमारी कंठदेशे तु चंडिका घंटिकां चित्रघंटा च महामाया च तालुके कामाक्षी चिबुकं रक्षेत् वाचं मे सर्वमंगला ग्रीवायां भद्रकाली च पृष्ठवंशे धनुर्धरी नीलग्रीवा वै कंठे नलिकां नलकूवरी स्कंदयो खड्गिनी रक्षेत् बाहू मे वज्रधारिणी हस्तयोर्दंडिनी रक्षेत् अंबिका चांगुलेषु च नखांशुलेश्वरी रक्षेत् कुक्षौ रक्षेत् कुलेश्वरी स्तनौ रक्षेन् महादेवी मनःशोक विनाशिनी हृदये ललिता देवी उदरे शूलधारिणी नावौ च कामिनी रक्षेत् गुह्यं गुह्येश्वरी तथा पूतना कामिका मृडं गुदे मयि सवाहिनी कट्यां भगवती रक्षेत् जानुनी विन्ध्यवासिनी जंगे महाबला रक्षेत् सर्वकाम प्रदायिनी गुल्फयोर्नारसिंही च पादपृष्ठे तु तैजसी पादांगुलीषु श्री रक्षेत् पादाधस्था लवासिनी नखान्दंष्ट्राकराली च केशाश्चैध
सर्वकेशनी रोमकूपेषु कौबेरी त्वचं वागीश्वरी तथा रक्तमज्जावसामांसान्यस्थि मेदांसि पार्वती अंत्राणि कालरात्रिश्च पित्तं च मुकुटेश्वरी पद्मावती पद्मकोशे कफे चूर्णमणिस्तथा ज्वालामुखेन कज्ज्वाला मवेद्या सर्वसन्धिषु शुक्रं ब्रह्माणि मे रक्षेत् छायं छत्रेश्वरी तथा अहंकारं मनोबुद्धि रक्षन् मे धर्मधारिणी प्राणापानौ तथा व्यान मुदानां च समानकं वज्रहस्ता च मे रक्षेत् प्राणं कल्याण शोभना रसे रूपे च गंधे च शब्दे स्पर्शे च योगिनी सत्वं रजस्तमश्चैव रक्षन्नारायणी सदा आयु रक्षतु वाराहि धर्मं रक्षतु वैष्णवी यश कीर्तिं च लक्ष्मीं च धनं विद्या च चक्रिणी गोत्रमिन्द्राणि मे रक्षेत् पशून् मे रक्ष चण्डिके पुत्रान् लक्ष्मीर्महालक्ष्मीर् भार्यां रक्षतु भैरवी पन्थानं सुपथा रक्षेन् मार्गं क्षेमकरी तथा राजद्वारे महालक्ष्मीर् विजया सर्वथा स्थिता रक्षाहीनं तु यत्स्थानं वर्जितं कवचेन तु तत्सर्वं रक्ष मे देवी जयन्ती पापनाशिनी पदमेकं न गच्छेत्तु यदिच्छेत्सु भवात्मनः कवचेनावृतो नित्यं यत्र यत्रैव गच्छति तत्र तत्रार्थलाभश्च विजया सर्वकामिका यं यं चिन्तयते कामं तं तं प्राप्नोति निश्चितं परमेश्वर्य मतुलं प्राप्स्यते भूतले पुमान् निर्भयो जायते मर्त्य संग्रामे स्वपराजिता त्रैलोक्ये तु भवेत् पूज्यं कवचेनावृतः पुमान् इदं तु देव्या कवचं देवानामपि दुर्लभं यः पठेत् प्रयतो नित्यं त्रिसन्ध्यं श्रद्धयान्विता दैवी कला भवेत् तस्य त्रैलोक्य स्वपराजिता जीवेत् वर्षशतं साग्र अपमृत्यो विवर्जिता नश्यन्ति व्याधयः सर्वे लोतापि स्फोटकादय स्थावरं जंगमं चैव कीर्तिमं चापि यद्विषम् अविचारीणि सर्वाणि मन्त्रयन्त्राणि भूतले भूचराखेचराश्चैव जलजाश्चोपदेशिका सहजा कुलजा माला डाकिनी शाकिनी तथा अन्तरिक्षचरा घोरा डाकिन्यस्य महाबल ग्रहभूत पिशाचाश्च यक्ष गन्धर्व राक्षसा ब्रह्म राक्षस वेताल कुष्माण्डा भैरवादय नश्यन्ति दर्शनात् तस्य कवचेन हृदि संस्थिते मनोन्नतिर्भवेत् राज्ञस्तेजो वृद्धिकरं वरं यशसा वर्धते सोऽपि कीर्तिमण्डित भूतले जपेत् सप्तशतीं चण्डीं कृत्वा तु कवचं पुरा यावत् भूमण्डलं दत्ते सशैल वनकाननं तावत् तिष्ठति मिन्देयां सन्तते पुत्रपौत्रिके देहान्ते परमं स्थानं यत्सुरैरपि दुर्लभं प्राप्नोति पुरुषो नित्यं महामाया प्रसादत लभते परमं रूपं शिवेन सामोदते श्रीजगदम्बार्पणमस्तु। मंत्रस्य शिवऋषि अनुष्टुप छंदः श्रीमा सरस्वती देवता श्री जगदम्बा प्रीत्यर्थे सप्तशती पाठांगत्वेन जपे पाठे विनियोगः। ओम नमः चण्डिकायै। मार्कण्डेय उवाच ओम विशुद्ध ज्ञान देहाय त्रिवेदी दिव्य चक्षुषे श्रेय प्राप्ति निमित्ताय नमः सोमार्धधारिणे सर्वमेतद्विजानीयान् मंत्राणाम विकीलकं सोऽपि क्षेममवाप्नोति सततं जाप्य तत्परः सिद्ध्यन्त्युच्चाटनादीनि वस्तूनि सकलान्यपि एतेन स्तुवतां देवी स्तोत्रमात्रेण सिद्ध्यति न मन्त्रो नौषधं तत्र न किञ्चिदपि विद्यते विना जाप्येन सिद्ध्येत सर्वमुच्चाटनादिकं समग्राण्यपि सिद्ध्यन्ति लोकशङ्कामिमां हर कृत्वा निमन्त्रयामास सर्वमेवमिदं शुभं स्तोत्रं वै चण्डिकायास्तु तच्च गुप्तं चकारस समाप्तेर्न च पुण्यस्य तां यथा वन्नियन्त्रणां सोऽपि क्षेममवाप्नोति सर्वमेवं न संशयः। कृष्णायां वा चतुर्दश्याम् अष्टम्यां वा समाहितः ददाति प्रतिगृह्णाति नान्यथैषा प्रसीदति इत्थं रूपेण कीलेन महादेवेन कीलितं यो निष्कीलां विदायैनं नित्यं जपति सस्फुटं स सिद्धः स गणः सोऽपि गन्धर्वो जायते
मृते नर न चैवाप्यतस्तस्य भयं क्वापि हजायते नापमृत्युव संयाति मृतो मोक्षमवाप्नुयात् ज्ञात्वा प्रारभ्य कुर्वीत न कुर्वाणो विनश्यति ततो ज्ञात्वैव सम्पन्न मिदं प्राप्यते बुधये सौभाग्यादि च यत्किञ्चित् दृश्यन्ते ललनाजने तत्सर्वं तत्प्रसादेन तेन जाप्यमिदं शुभं शनैस्तु जप्यमानेऽस्मिन् स्तोत्रे सम्पतिरुच्यते भवत्येव समग्रापि तथा प्रारभ्यमेव तत् ऐश्वर्यं यत् प्रसादेन सौभाग्यारोग्य सम्पदा शत्रुहानि परो मोक्ष स्तूयते सा न किं जनै। ओम श्री जगदम्बार्पणमस्तु चिंतित मनोरथ सिद्धिरस्तु संकल्प सिद्धिरस्तु। स्तोत्रम् अस्य श्री अर्गला स्तोत्र मंत्रस्य विष्णु ऋषि अनुष्टुप छन्दः श्री महालक्ष्मीर्देवता श्री जगदम्बा प्रीतये सप्तशती पाठाङ्गत्वेन पाठे विनियोगः। ओम नमः चण्डिकायै। ओम मार्कंडे य उवाच ओम जयंती मंगला काली भद्रकाली कपालिनी दुर्गा क्षमा शिवा धात्री स्वाहा स्वधा नमोस्तुते। जय त्वं देवी चामुंडे जय भूतार्तिहारिणी जय सर्वगते देवी कालरात्रि नमोस्तुते। मधुकैटभ विद्रावी विधात्री वरदे नमः। रूपं देहि जयं देहि यशो देहि दुषो जहि महिषासुर निर्णासी भक्तानां सुखदे नमः। रूपं देहि जयं देहि यशो देहि दुषो जहि रक्तबीजवदे देवी चण्डमुण्ड विनाशिनी। रूपं देहि जयं देहि यशो देहि दुषो जहि शुम्भस्यैव निशुम्भस्य धूम्राक्षस्य च मर्दिनी। रूपं देहि जयं देहि यशो देहि दुषो जहि वदिताङ्घ्रि युगे देवी सर्वसौभाग्यदायिनी। रूपं देहि जयं देहि यशो देहि दुषो जहि अचिन्त्य रूप चरिते सर्वशत्रु विनाशिनी। रूपं देहि जयं देहि यशो देहि द्विषो जहि नतेभ्यः सर्वदा भक्त्या चण्डिके दुरितापहे। रूपं देहि जयं देहि यशो देहि द्विषो जहि स्तुवद्भ्यो भक्तिपूर्वं त्वं चण्डिके व्याधिनाशिनी। रूपं देहि जयं देहि यशो देहि द्विषो जहि चण्डिके सततं ये त्वाम् अर्चयन्ति भक्तिदा। रूपं देहि जयं देहि यशो देहि द्विषो जहि देहि सौभाग्यम् आरोग्यं देहि मे परमं सुखं। रूपं देहि जयं देहि यशो देहि द्विषो जहि विदेहि द्विषदां नाशं विदेहि बलमुच्चके। रूपं देहि जयं देहि यशो देहि द्विषो जहि विदेहि देवि कल्याणं विदेहि परमां श्रियं। रूपं देहि जयं देहि यशो देहि द्विषो जहि सुरासुर शिरोरत्न निगृष्ट चरणिम्बिके। रूपं देहि जयं देहि यशो देहि द्विषो जहि विद्यावन्तं यशस्वन्तं लक्ष्मीवन्तं जनं कुरु। रूपं देहि जयं देहि यशो देहि द्विषो जहि प्रचण्ड दैत्य दर्पग्ने चण्डिके प्रणताय मे। रूपं देहि जयं देहि यशो देहि द्विषो जहि चतुर्भुजे चतुर्वक्त्र संस्तुते परमेश्वरी। रूपं देहि जयं देहि यशो देहि द्विषो जहि कृष्णेन संस्तुते देवी शाश्वत भक्त्या सदाम्बिके। रूपं देहि जयं देहि यशो देहि द्विषो जहि हिमाचल सुतानाथ संस्तुते परमेश्वरी। रूपं देहि जयं देहि यशो देहि द्विषो जहि इंद्राणी पति सद्भाव पूजिते परमेश्वरी। रूपं देहि जयं देहि यशो देहि द्विषो जहि देवी प्रचंड दुर्दंड दैत्य दर्प विनाशिनी। रूपं देहि जयं देहि यशो देहि द्विषो जहि देवी भक्ता जनोद्दाम दत्तानंदोदयंबिके। रूपं देहि जयं देहि यशो देहि द्विषो जहि पत्नी मनोरमां देहि मनोवृत्तानुसारिणीं तारिणीं दुर्ग संसार सागरस्य कुलोद्भवाम्। इदं स्तोत्रं पठित्वा तु महास्तोत्रं पठेन्नर सतु सप्तशती संख्या वरमाप्नोति संपदाम्। ओम श्री जगदम्बार्पणमस्तु।
ओम मध्यम चरित्रस्य विष्णुरिषे महालक्ष्मीर्देवता उष्णेक्षन्दः शाकंभरी शक्ति दुर्गा बीजं वायुस्तत्वं यजुर्वेदस्वरूपं श्री महालक्ष्मी प्रीत्यर्थं मध्यम चरित्र पाठे जपि विनियोगः। ओम ध्यानम् अक्षरक परसुं गदेषु कुलिशं पद्मं धनुष्कुण्डिकां दण्डं शक्तिमसिं च चर्म जलजं घण्टां सुराभाजनं शूलं पाशसुदर्शने च ददतिं हस्तै प्रसन्नाननां सेवे शैरिभिमर्दिनीमिह महालक्ष्मीं सरोजस्थिताम्। ओम ह्रीं ऋषिरोवाच देवासुरमद्युद्धं पूर्णमब्धशतं पुरा सुरमहिषेसुराणामधिपे देवानां च पुरन्दरे तत्र सूरैर्महावीर्यै देवसैन्यं पराजितं जित्वा च सकलान् देवान् निद्रोभुन्महिषासुर ततः पराजिता देवा पद्मयोनिं प्रजापतिं पुरस्कृत्य गतास्तत्र यत्रे स गरुणध्वजौ यथावृतं तयोस्तद्वन् महिषासुरचेष्टितं त्रिदशा कथयामासुर देवाविव विस्तरं सूर्येन्द्राग्निनिलेन्दुना यमस्य वरुणस्य च अन्येषां चाधिकारांस स्वयमेवाधितिष्ठति स्वर्गान् निराकृता सर्वे तेन देवा गणा भुवि विचरन्ति यथामर्त्या महिषेण दुरात्मना एतद्वा कथितं सर्वम् अवरारे चेष्टितं शरणं वा प्रपन्नास्मो वदस्तस्य विचिन्तताम् एत्थं निशम्य देवानां वचांसि मधुसूदन चकार कोपं सम्भुश्च भ्रुकुटे कुटिलाननौ ततोतिकोपपूर्णस्य चक्रिणो वदनात् तदा निश्चक्राममतेजो ब्रह्मण शङ्करस्य च अन्येषां चैव देवानां शक्रादीनां शरीरत निर्गतं सुमतेजस्तच्चैकं समगच्छत अतीव तेजसा कूटं ज्वलन्तमिव पर्वतं ददृशोस्तेजोऽसुरास्तत्र ज्वालाव्याप्तदिगन्तरम् अतुलं तत्र तेज सर्वदेव शरीरजम् एकस्तं तत भुन्नारी व्याप्तलोकत्रयं तुषा यदा भूच्छाम्भवं तेजस्तेन जायतमो तन्मुखं यम्येन चाभवन् केशा बाहवो विष्णुतेजसा सौम्येन स्तनर्युग्मं मध्यं चन्द्रेण चाभवत् वारुणे च जङ्गोरु नितम्बस्तेजसा भुवः ब्राह्मणस्तेजसा पादौ तदङ्गुल्योरुकतेजसा वसूनां च करागुल्यं कौबेरेण च नासिका तस्यास्तु दतसां सम्भूता प्राजापत्येन तेजसा नयनत्रिथं जज्ञे तथा पावकतेजसा भुरौ च सन्ध्योस्तेजः श्रवणवनिलस्य च अन्येषां चैव देवानां सम्भवस्तेजसां शिव तथा समस्तदेवानां तेजोराशि समुद्भवां तां विलोक्य मुदं प्रापुरमरा महिषार्दितः शूलं शूलाद्विनिष्कृष्य ददौ तस्य पिनाकधृक् चक्रं च दत्त्वा कृष्ण समुपाद्य स्वचक्रत शङ्खं च वरुणं शक्तिं ददौ तस्य हुतासन मारुतो दत्त्वा शापं बाणपूर्णे तथेषुधि वज्रमिन्द्र समुत्पाद्य कुलिशादमराधिपः ददौ तस्य सहस्राक्ष घण्टामैरावदाद्गदात् कालदण्डमोदण्डं पाशं चम्बूपतिर्ददौ प्रजापतिश्चाक्षमालां ददौ ब्रह्म कमण्डलुं समस्तरोमकूपेषु निजरस्मिन् दिवाकर कालस्य दत्त्वान् खड्गं तस्याश्चर्म च निर्मलं चिरोदश्चामलं महार अजरे च तथाम्बरे चूडामणिं तथा दिव्यं कुण्डले कटकानि च अर्धचन्द्रं तथा शुभ्रं केयूरान् सर्वबाहुषु नुपुरोऽभिमलतत्त्वद् ग्रैवेयकमनुत्तमम् अङ्गुलीयकरत्नानि समस्तस्वाङ्गुलीषु च विश्वकर्मा ददौ तस्यै परशुं चातिनिर्मलम् अस्त्राणि एकरूपाणि तथा वेद्यं च दंशनम् अम्लानं पङ्कजमालां शिरस्युरचितापरम् अदज्जलधिस्तस्यै पङ्कजं चातिशोभनं हिमवान् वाहनं सिंहं रत्नानि विविधानि च ददाव शून्यं सुरया पानपात्रं धनाधिपः शेषस्य सर्वनागेषु मामणि विभूषितं नागहारं ददौ तस्यै दत्तेय पृथिवीमिमाम् अन्यैरपि सुरैर्देवी भूषणैरायुधैस्तथा सम्मानिता ननादोच्चे सट्टासा मुहुर्मुहुः तस्य नादेन घोरेण कृष्णमा पूरितं नभः अमायताति महता प्रतिशब्दो महानभोच्चक्षुभु सकलाल्लोका समुद्राश्च सकम्बिरे चचालवसुधाचेलु सकलाश्च महीधरा जयति देवाश्च मुदा तामुचो सिंहवाहिनीं तुष्टुर्मुनयश्चैनं भक्तिनम्रात्ममूर्तय दृष्ट्वा समस्त संक्षुब्धं त्रैलोक्यमरारय सन्नद्धाखिल सैन्यास्ते समुतस्तु रुदायुध आकिमेतति क्रोध आभास्य महिषासुर अभ्यधावतं शब्दम् अशेषैर्सुरैर्वृतः सददस ततो देवीं व्याप्तलोकत्रयं तुषा पादाकरान्तनतभुवं किरीटो लिखिताम्बरां क्षोभिताशेषपातालां धनुर्जानि स्वनेनतां दिशो भुजसहस्रेण समन्ताद्व्यप्य संस्थितां ततः प्रववृते युद्धं तया
तया देव्या सुरद्विषां सस्तास्तैर्बहुधा मुक्तैरातिविद दिगन्तरं महिषासुर सेनानिश्चक्षुराख्यो महासुरः युयुधे चामरस्सान्य चतुरंग बलान्वितः रथानामयुते षड्भिरुदग्राख्यो महासुर अयुध्यतायुतानां च सहस्रेण महानु पञ्चाशद्भिस्सनीतिरशिलोमा महासुर अयुतानां सते षड्भिर्वास्कलो युधेरणे गजवाजी सहस्रौ घेरैरनेकै परिवारितः वृतो रथानां कोट्या च युद्धे तस्मिन् युध्यत बिडालाख्ययुतानां च पञ्चाशद्भिरथायुते युयुधे संयुगे तत्र रथानां परिवारितः अन्ये च तत्र युतसो रत्नागैर्वृता युयुधे संयुगे देव्या स तत्र महासुर कोटि सहस्रयुतो रथानां दन्दिनां तथा हयानां च वृतो युद्धे तत्र भुन्महिषासुर तोमरै विन्दिपालैः स शक्तिवीरमुसलैस्तथा युयुधो संयुगे देव्या खड्गै परशुभट्टिशैः केचित् च चिक्षुभु शक्ति केचित् पाशास्तथा परे देवी खड्गप्रहारैस्तु तेतमन्तो प्रचक्रमु सापि देवी ततस्सानि शस्त्राणि चण्डिका लीलैव प्रचिच्छेद निजशस्त्रार्षवर्षिणी अनायस्तानना देवी स्तूयमाना सुरर्षिभिः मुमुचासुरदेहेषु शस्त्रस्त्राण्येश्वरी सोपि कृतोदुत सटो दिव्यवाहन केसरी चचार सुरसैन्येषु वनिष्विव हुतासन निःश्वासान्मुमुचे यास्स युद्धमाना रणिम्बिका त एव सद्य सम्भूता गणाशत सहस्रश युयोधुस्ते परशुभिर्भिन्दिपाला शिपट्टिशैः नाशयन्तो सुरगणान् देवी शक्त्युपब्रह्मिता अवादयन्त पटान् गणासङ्घास्तथा परे मृदगराश्च तथैवन्ये तस्मिन् युद्ध महोत्सवे ततो देवी त्रिशूलेन गदया शक्तिवृष्टिभिः खड्गादिभिश्च शततो निजगान महासुरान् पातयामास चैवान्या घण्टास्वन विमोहितान् असुरान् भुवि पाशेन बद्ध्वा चान्य न कर्षयत् केचित् द्विधा कृतास्तीक्ष्णे खड्गपातैस्तथा परे विपोथिता निपातेन गदया भुवि सेरते बेमुश्च केचित् रुधिरं मुसलेन वृषामता केचित् निपातिता भूमौ भिन्नाशूलेन वक्षसि निरन्तरा सरौघेण क्रेता केचित् द्रणाजिरे सेनानुकारिण प्राणान् मुमुचस्त्रे दशार्दन केशाश्चिद्भाव छिन्न छिन्नग्रीवास्तथा परे शिरांशेपेतुरन्ये सामध्यमते विदारे च विच्छन्न संगास्त्व परे पेतुरूप्यं महासुर एकवावच्छिचरणा केचिद्देव्या दुधाकृता छिन्नेऽपि चान्ये शिरसि पतिता पुनरुत्थिता कबन्धायुधुर्देव्या गृहीता परमायुध नन्दितोश्चा परे तत्र युद्धे तुर्यलयाश्रिताः कबन्धाश्चिन्न शिरस खड्गशक्तिष्ठिपाणय तिष्ठते ते भासन्ते देवी मन्ये महासुरा बातितैरतनागस्य वसुरैः स वसुन्धरा अगम्य साववत् तत्र यत्र वुत्स महारणः शोणितौगमान् अद्य सद्यस्तत्र प्रशुश्रुवुः मध्ये चासुरसैन्यस्य वारणां सुरवाजिनां क्षणेन तन्महासैन्यमसुराणां तथाम्बिकां इन्ये क्षयमथा वन्ये स्त्रीणदारु महाचयं स च सिंहो महानादमुत्सृजन्तुतकेसरः शरीरेभ्यमराणीनामसूनीव विचिन्वति देव्या गणैस्तैस्तत्र कृतं युद्धं महासुरैः यथैषां तु सुरदेवा पुष्पवृष्टिमुचोदिभिः ओम स्वस्ति श्री मार्कण्डेय पुराणे श्रावणिक वनन्तरे द्वितीयोत्सव श्री जगदम्बार्पणम् ओम प्रथम चरित्रस्य ब्रह्मा ऋषि महाकाली देवता गायत्री छन्दः नन्दा शक्ति रन्तदन्तिका बीजम् अग्निस्तत्त्वं ऋग्वेद स्वरूपं श्री महाकाली प्रीत्यर्थे प्रथम चरित्र पाठे जपे विनियोगः ध्यानं खड्गं चक्र गदेषु चापपरिघाञ्छूलम्बुषण्णिं शिर शङ्खं सन्ददतिं करे स्त्रीणैनां सर्वाङ्गभूषावृतां नीलास्मद्युतिमास्य पाददशकां सेवे महाकालिकां यामस्तौत्सपिते हरौ कमलजो हन्तुं मधुं कैटभम् ॐ नमः चण्डिकायै ॐ ऐं मार्कण्डेय उवाच सावर्णी सूर्यतनयो यो मनो कथतेष्टमा निशामय तदुत्पत्तिं विस्तरात् गदतो मम महामायानुभावेन यथा मन्वन्तराधिपः स बभूव महाभाग सावर्णीस्तनयोरवे स्वारोचिसन्तरे पूर्वं चैत्रवंश समुद्भव सुरथो नाम राजा भूत् समस्ते क्षितिमण्डले तस्य पालयत सम्यक् प्रजापुत्रा निवौरसान् बभूव शत्रवो भूपा कोला विद्वंसिनस्तदा तस्य तैरभवद्युद्धमतिप्रबलदण्डिना न्यूनैरपि सतेर्युद्धे कोला विद्वंसिविर्जिता ततः स्वपुरयमातो निजदेशाधिपो भवत् आक्रान्तः स महाभागस्तैस्तदा प्रबलार्वि
अमात्यैर्वरविरदुष्टै दुर्बलस्य दुरात्मभिः कोशो बलं चापहृतं तत्रापि स्वपुरे तथा ततो मृगयव्याजेन हृतस्वाम्य सभूपति एकाकीयमारुह्य जगाम गानं वनं स तत्राश्रममद्राक्षि द्विजवर्यस्य मेधस प्रशान्तस्वापदाकीर्णं मुनिशिष्यो पशोभितं तस्थो कंश्चित् सकालं च मुनिना तेन सत्कृत इतश्चेतश्च विचरस्तस्मिन् मुनिवराश्रमे सोचिन्तयत्तदा तत्र महत्वा कृष्णचेतना मत्पूर्वै पालितं पूर्वं मया हीनं पुरं हि तत् मद्वृत्त्यैस्तैरसद्वृत्त्यैर्धर्मता पाल्यते न वा न जाने स प्रधानो मे शूरास्ति सदा मद मम वैरिव संयात कान् भोगान्नुपलप्स्यते ये ममानुगता नित्यं प्रसादादनभोजने अनुवृत्तिं दुर्वन्त्यद्य कुर्वन्त्यन्यमहीवृताम् असम्यग्व्ययशीलैस्तैः कुर्वद्भिः सततं व्ययं सञ्चितसोति दुःखेन क्षयं कोशो गमिष्यति एतच्चान्यच्च सततं चिन्तयामास पार्थिव तत्र विप्राश्रमाभ्यासे वैषमेकं ददर्शसः स पृष्ठस्तेन कस्त्वम्बो हेतुसा गमनेत्रकः सशोकैव कस्मातं दुर्मना इव लक्ष्यसे इत्याकरणवचस्तस्य भूपते प्रणयोदितं प्रत्युवाच सतं वैश्य पश्रयावनतो नृपं वैश्य उवाच समाधिर्नाम वैश्योऽहम् अनुत्पन्नो धनिनां कुले पुत्रधारे निरस्तस्त धनलोभाद साधुवे वेनश्च धनिर्धारे पुत्रिराधाय मे धनं वनमभ्यागतो दुःखे निरस्तस्ताप्त बन्धुभिः सोऽहं न वेत्ति पुत्राणां कुशला कुशलात्मिकां प्रवृत्ति स्वजनानां च धाराणां च त्र संस्थितः किं नु तेषां गृहे अक्षेमम् अक्षेमं किं नु साम्प्रतं कथं ते किं नु सद्वृत्ता दुर्वृत्ता किं नु मे सुतः राजा उवाच यैर्निरस्तो भवान् लोब्धैर्पुत्रधारादिभिर्धनैः तेषु किं भवतः स्नेहम् अनुवदनाति मानसं वैश्य उवाच एवमेतद्यथा प्राह भवान्नस्मद् गतं वच किं करोमि न वदनाति मम निष्ठुरतां मनः यैषान्त्यज्य पित्रे स्नेहं धनलोब्धैर्निराकृतः पतिस्वजनहार्जं च हर्दिते स्वे वमे मनः किमे तन्न विजानामि जानन्नपि महामते यत्प्रेम प्रवणं चित्तं विगुणेष्वपि बन्धुषु तेषां कृते निःश्वासो दुर्मनस्यं च जायते करोमि किं यन्न मनस्ते स्वप्रीतिषु निष्ठुरं मार्कण्डेय उवाच ततस्थो सहितो विप्र तं मुने समुपस्थितौ समाधिर्नाम वैश्यसौ स च पार्थिव सत्तमः कृत्वा तु तौ यथा न्यायं यथार्हं तेन संविदम् उपविष्टो कथाकाशीर्चक्रतुर्वैश्य पार्थिवौ राजा उवाच भगवस्त्वामहं प्रष्टुमिच्छामेकं वदत्स तत् दुःखाय यन्मे मनसा स्वचित्ताय ततां विना मम त्वगतराजस्य राजङ्गेष्वखिलेष्वपि जानतोऽपि यथाज्ञस्य किमेतन्मुनि सत्तम अयं च निकृतपुत्रैर्धारे वृत्त्यैस्ततो जितः स्वजनेन च सत्यक्तेषु हार्दि तथाप्यति एवमे सतताहं च द्वाभ्यप्यन्त दुःखितौ दृष्टदोषेऽपि विषये मम त्वा कृष्टमानसौ तत्किमेतन्महाभाग यन्मोहो ज्ञानिरोरपि ममास्य च भवत्येषा विवेकानन्दस्य मूढता ऋषिरो उवाच ज्ञानमस्ति समस्तस्य जन्तोर्विषयगोचरे विषयस्य महाभाग याति चैवं पृथक् पृथक् दिवान्दा प्राणिना केचित् दात्रावन्दास्तथा परे केचित् दिवा तथा रात्रौ प्राणिनस्तुल्यदृष्टया ज्ञानिनो मनुजा सत्यं किं तु तेन हि केवलं यतो हि ज्ञानिना सर्वे पशुपक्षी मृगादय ज्ञानं च तन्मनुष्याणां यत्तेषां मृगपक्षिणां मनुष्याणां च यत्तेषां तुल्यमन्य तथोभयो ज्ञानपि सति पश्येतां पतंगाचान् वचनसुचो कर्णमोक्षादितान् मोहात् पीड्यमानान् अपक्षुधा मनुषा मनुजा व्याघ्र साविलासा सुतान् प्रति लोभत्वत्युपकाराय नन्वितां किं न पश्यसि तथापि मतावर्ते मोहगर्ते निपातिता महामाया प्रभावेण संसार स्थितिकारिण्या तन्नात्र विस्मयकार्यो योगनिद्रा जगत्पते महामाया रेश्चैषा तया सम्मोह्यते जगत् ज्ञानिनामपि चेतांसि देवी भगवती सा बलादाकृष्य मोहाय महामाया प्रयच्छति तया विसृजते विश्वं जगदेतत् चराचरं सैषा प्रसन्न वरदा निर्णां भवति मुक्तये सा विद्या परमा मुक्तिर्हेतुभूता सनातनी संसार बंध हेतुश्च सैव सर्वेश्वरेश्वरी राजा उवाच भगवान् काय सा देवी मामायति यं भवान् ब्रवीति कथमुत्पन्ना सा कर्मस्याः किं द्विज यत्प्रवाच सा देवी यत्स्वरूपा यदुद्भवा तत्सर्वं श्रोतुमिच्छामि तत्त्वो ब्रह्मविदाम्बर ऋषिरो उवाच नित्यैव सा जगन्मूर्तिस्तया सर्वमिदं तथं तथापि तत्समु
समुत्पत्तिर्बहुधा श्रियतां मम देवानां कार्यसिद्ध्यर्थम् आविर्भवति सा यदा उत्पन्नोति तदा लोके सा नित्यापि विधीयते योग निद्रां यदा विष्णु जगत्ये कारणवैकृते आस्तेर्यस्य च मजकल्पान्ते भगवान् प्रभु तदा द्वावसुरो घोरो विख्यातो मधुकैटभो विष्णुकारणमलोद्भूतो अन्धुं ब्रह्मणमुद्यतो सनाभिकमले विष्णु स्थितो ब्रह्म प्रजापति दृष्ट्वा तावसुरो चोग्रं प्रसुप्तं च जनार्दनं तुष्टाव योग निद्रां ताम् एकाग्रहदयस्थितः विबोधनार्थय हरिर्हरिनेत्रा कृतालयं विश्वेश्वरीं जगदात्रीं स्थितिसंहारकारिणीं निद्रां भगवते विष्णोरतुलां तेजसा प्रभो ब्रह्म उवाच त्वं स्वा त्वं सदा त्वं हि वषट्कार स्वरात्मिका सुधा त्वमक्षरे नित्ये त्रिधमात्रात्मिका स्थिता अर्धमात्रा स्थिता नित्यायानुचार्या विशेषतः त्वमेव सन्ध्या सावित्री त्वं देवी जननी परा त्वयि तद्धारते विश्वं त्वयि तत्सृजते जगत् त्वयि तत्पाल्यते देवी त्वमस्यन्त्ये च सर्वदा बेश्रेष्ठौ सृष्टिरूपा त्वं स्थितिरूपा च पालने तथा संहृतिरूपान्ते जगतोऽस्य जगन्मये महाविद्या महामाया महामेधा महास्मृति महामोहा च भवति महादेवी महासुरी प्रकृतिस्त्वं च सर्वस्य गुणत्रय विभाविनी कालरात्रि महारात्रि मोहरात्रिश्च दारुणा त्वं श्रीस्त्वं ईश्वरी त्वं ह्रीस्त्वं बुद्धिर्बोधलक्षणा लज्जा पुष्टि तथा तुष्टि त्वं शान्ति क्षान्तिरेव च खड्गिनी शूलिनी घोरा गदिनी चक्रिणी तथा शङ्किनी चापिनी बाणा भुषुण्डी परिघायुधा सौम्या सौम्यतरा शेषा सौम्येभ्यस्त्वति सुन्दरी परा पराणां परमा त्वमेव परमेश्वरी यच्च किञ्चित् क्वचित् वस्तु सदसत्वाखिलात्मिके तस्य सर्वस्य या शक्ति सात्वं किं स्तूयसे तदा य त्वया जगत्सृष्टा जगत्पात्यातियो जगत् सोऽपि निद्रा संनीता कस्त्वं स्तोतुमीश्वर विष्णु शरीर ग्रहणम् आमिषान एव च कारितास्ते यतो तस्त्वं कस्तोतुं शक्तिमान् भवेत् सात्वमेत्तं प्रभावै स्वरुदारे देवी संस्तुता मोहयितो दुरादर्शा वसुरो मधुकैटभो प्रबोधं च जगत्स्वामी नियतामच्युतो लघु बोधसक्रिय तामस्य अन्तुमेतो महासुरौ ऋषिरौ उवाच एवं स्तुता तदा देवी तामसी तत्र मेधसा विष्णु प्रबोधनार्थाय नियन्तुं मधुकैटभो नेत्रासिनासिका बाहु हृदय व्यस्तथो रसः निर्गम्य दर्शने तस्थो ब्राह्मणो व्यक्तजन्मना उक्तस्थौ च जगन्नाथस्तया मुक्तो जनार्दन एकारणवे स यना तथा स ददृशे चतौ मधुकैटभो दूरात्मा अतिवीर्य पराक्रमो क्रोधारक्ते क्षणावत्वं ब्राह्मण जनितोद्यमो समुत्थाय ततस्ताभ्यां युयुधे भगवान् हरि पंचवर्ष सहस्राणि बाहु प्रारणो विभो तामप्यति बलोन्मत्तो महामाया विमोहितो उक्तवन्तो रसमत्तो ब्रियतामिति केशवं श्री भगवान् उवाच भवेतामद्य मे तुष्टौ मम वद्या उवावपि किमन्येव ऋणात्र एतावद्धि वृतं मम ऋषिरुवाच वञ्चिताभ्यामिति तदा सर्वमापोमयं जगत् विलोक्याताभ्यां गदितो भगवान् कमलेक्षणः आवां जैर्नयत्रोर्वे सलिलेन परिप्लुता ऋषिरुवाच तते त्यक्ता भगवता शङ्खचक्रा गदाभृता कृत्वा चक्रेण वैच्छिन्ने जगने शिरसि तयो एवमेषा समुत्पन्ना ब्राह्मणा संस्तुता स्वयं प्रभावमस्य देव्यास्तु भूयश्रेणो वदामि ते ओम ऐं अस्य स्वस्ति श्री मार्कण्डे पुराणे श्रावणिके मन्वन्तरे देवी महात्म्ये प्रथमोत्सवः श्री जगदम्बार्पणमस्तु ध्यानम् उद्याद्भानुसहस्रकान्तिमरुणाक्षोमां शिरोमालिकां रक्तालिप्तपयोधरां जपवटीं विद्यामवेतिं वरं हस्ताब्जैर्दधतीं त्रिनेत्रविलसद्वक्तारविन्दश्रियं देवीं बद्धैमांसुरत्नमुकुटां वन्दे रविन्दस्थिताम् ॐ ऋषिरुवाच नियन्यमानं तत्सैन्यम् अवलोक्य महासुर सेनानिश्चिक्षुर कोपाद्ययोद्धूमथाम्बिकां सदेवी सरवर्षेण भवर्षा समरेशुर यथा मेरुग्रे शृंगं तोयवर्षेण तोयदा तस्य चित्वा ततो देवी लीलयैव सरोत्करान् जगानतुरगन्वाडेर्यन्दानं चैव वाजिनं चिच्चेदचदनु सद्यो ध्वजं चाति समुच्छ्रितं बिभ्याद चैव गात्रेषु छिन्नधन्वा नमासुगै स छिन्नधन्वा विरतो अतस्व अतसारथि अभ्यधावतां देवी खड्गचर्म धरोसुरः सिंहमात्य खड्गेन तीक्ष्णधारेण मूर्धनि आजगान भुजे सभ्ये देवीमप्यतिवेगवान् तस्य खड्गभुजं प्राप्य पपलानि प्रनन्दन ततो जग्राह शूलं स कोपदरुणलोचन चिक्षेप ततस्तत्तु भद्रकाल्यं महासुरः
ज्वाजल्यमानं तेजोभिरभिबिम्ब बिमाम्बर दृष्ट्वा तदा पतच्छूलं देवीशूलम् अमुञ्चत तच्छूलं स तदा तेन नीतं स च महासुर अति तस्मिन् महावीर्ये महिषस्य समुपतौ आजगाम गजारूढश्चामरस्त्री दशार्दनः सोऽपि शक्ति मुमुचात दिव्यस्तामम्बिकाद्रुतम् ओङ्काराभियता भूमौ पातयामास निष्प्रभां भग्नां शक्ति निपतितां दृष्ट्वा क्रोध समन्वितः चिक्षेपचामरशूलं माणेस्ततवेशाचिनः ततः सिंह समुत्पत्य गजकुम्भान्तरे स्थितः बाहु युद्धेन युधे तेनोच्च स्त्री दशारिणा युद्धमानौ ततस्तौ तु तस्मान्नागान् महिं गतौ युधातेति संरब्धौ प्रहारैरतिदारुणै ततो वेगात् समुत्पत्य निपत्य च मृगारिणा करप्रहारेण शिरस्सामरस्य पृथक्कृत उदग्रसरणे दिव्या शिलावृक्षा दिविर्हत दन्तमुष्टितरैश्चैव करालश्च निपातिता देवी कृता गदापातैः चूर्णयामास चोद्धतं भास्कलं बिन्दिपालेन वाणेस्ताम्रं तथान्धकम् उग्रश्च वीर्यं च तथैव च महानो त्रिनेत्रा च त्रिशूलेन जगान परमेश्वरी बिडालस्य सिनाकायत् पातयामास वैशिर दुर्मुखौ चौभो शरीरैर्निन्येमक्षयम् एवं संस्यमाणे तु स्वसन्ये महिषासुर महिषेण स्वरूपेण त्रासयामास तान् गणांश्चित् तुण्डप्रहारेण खुरचेपैस्तथा परान् लाङ्गुलतानि तान्यान् शृङ्गाभ्यां च विदारितान् वेगेन कांसितपरान् नादेन भ्रमणेन च निःश्वासपवनेनान्यन् पातयामास भूतले निपत्य प्रथमानिकमभ्युधावत सोऽसुर सिंहम् अन्तु महादेव्या कोपं कृजाक्रे ततोऽम्बिका सोऽपि कोपन् महावीर्य खुरचूर्ण महितल शृङ्गाभ्यां पर्वतानुश्चिक्षेप च ननाद च वेगभ्रमणवीक्षुणा महितस्य व्यसिर्यत लाङ्गुलेन तस्साब्दे प्लावयामास सर्वसा धूतशृङ्गवेन्न स खड्गं ययुर्गण श्वासानिलास्तसतो निपेतुर्नभसोचला इति क्रोध समद्मातम् आपतन्तं महासुरं दृष्ट्वा सा चण्डिका कोपं तद्ददाय तदा करो सा क्षिप्ता तस्वै पासं दम्भवन्द महासुरं तत्याज महिषं रूपं सोऽपि बद्ध्व महामृते ततः सिंहो भवत् सद्य यावत् तस्यां विकासिरा छिन्नत्ति तावत् पुरुषः खड्गपाणिरदृश्यत तत एवासु पुरुषं देवी चिचेदशायके तं खड्ग चर्मणा सार्धं ततः शोभुन्महागज करेण च महासिंहं तं च कर्ष जगर्ज च कर्षतस्तु करं देवी खड्गेन निरक्रेन्त ततो महासुरो भूयो महिषम् उपरास्थित तथैव शोभयामास त्रैलोक्यं सचराचरं ततः कृता जगन्माता चण्डिका बनमुत्तम पपु पुनः पुनः शैव जासारूढलोचन ननर्दचासुर सोऽपि बलवीर्य मधुतविषाणाभ्यां च चिक्षेप चण्डिकां प्रति भूधरान् साचतान् पैतास्तेन चूर्णयन्ति सरोत्करे उवाच मधुद्धूत मुखरागा कुलाक्षरं देव्यो उवाच गर्ज गर्ज क्षणमूढ मधु यावत् पिबाम्यहं मया त्वय्यदितिरैव गर्जिष्यन्त्या सुदेवता ऋषिरोवाच एवं मुक्ता समुत्पत्य सारूढा तं महासुर पादेन क्रम्य कण्ठे च शूलनेन मताडयत् ततः सोऽपि पदाक्रान्तस्तया निजमुखात् ततः अर्धनिष्क्रान्त एवासि देव्यवीर्येण संवृत अर्धनिष्क्रान्त एवासि युद्धमान महासुर तया मासिना देव्या शिरस्थित्वा निपातितं ततो आकृतं सर्वं दैत्यसैन्यं ननासत पार्श्वं परमं जग्मु सकला देवतागणा तुष्टुवस्तां सुरा देवीं सादिभ्यैर्महर्षिभिः जगुर्गन्धर्वपतयो नन्दितो चाप्सरो गणः ओम स्वस्ति श्री मार्कण्डेयपुराणे श्रावणिकमनन्तरिदेमात्मे तृतीयोत्सवः श्री जगदम्बार्पणम् ओम चतुर्थोऽध्यायः ओम कालाभ्रावां घटाक्षैररिकुलवैदां मौलिबद्धेन्दुरेखां शङ्खं चक्रं कृपाणं त्रिसिंहविकरैरुद्वहन्तीं त्रिनेत्रां सिंहस्कन्धाधिरूढां त्रिभुवनमखिलं तेजसा पूरयन्तीं ध्याये दुर्गां जयाख्यां त्रिदशपरिवृतां सेवितां सिद्धिकामयी ओम ऋषिरोवाच सक्रादय सुरगणा नियतेतिवीर्ये तस्मिन् दुरात्मनि सुरारिबले च देव्या तां तोष्टुवो प्रणतिनं रसिरोधरां सा वाग्विपहर्षपुल लकोद्गमचारुदेहा देव्यायया ततमिदं जगदात्मसाक्षा निस्से सदैव गणशक्ति समूहमूर्त्या तामम्बिकामखिलदेव महर्षि पूज्यां भक्त्या नतास्म विददातु शुभानिशान यस्या प्रभावमतुलं भगवान् अनन्तो ब्रह्मा रसनैव वक्तुमलं बलं च सा चण्डिकाखिल जगत् परिपालनाय नाशाय च शुभ भवयस्य मतिं करोतु या श्री स्वयं सुकृतिनां भवनेश्वलक्ष्मी पापात्मनां कृतधियां हृदये सुबुद्धि श्रद्धा सतां कुलजना प्रभवस्य लज्जा तां त्वां
त्वं न तस्म परिपालय देवी विश्वं किं वर्णयाम तव रूपमचिन्तमेतत् किं चाति वीर्यमसुरक्षयकारि भूरि किं च हवेषु चरितानि तवाद्भुतानि सर्वेषु देव्यसुरदेव गणाधिकेषु हेतु समस्त जगतां त्रिगुणापि दोषैर्नज्ञायसे हरिहरादिभिरप्यपारा स्रवाश्रयामि किलमिदं जगदं सबूतमव्याकृता हि परमा प्रकृतिस्त्वमाद्या यस्या समस्त सुरता समुदीरणेन तृप्तिं प्रयाति सकलेषु मुखेषु देवी स्वासि वै पितृगणस्य तृप्तिहेतु उच्चार्यसे त्वमतैव जनैः स्वदा च या मुक्तिहेतुरविचिन्त्य महाव्रता त्वम् अभ्यस्यसे सुनियतेन्द्रिय तत्त्वसारे मोक्षार्थिभिर्मुनिभिः समस्त दोषैर्विद्या सिजा भगवती परमाहि देवी शब्दात्मिका सुविलर्घ्य सुसाम्निधान्यं मुद्गीतरम्य पद पाठवतां च साम्नां देवी त्रयी भगवती भवभावनाय वार्ता च सर्व जगतां परमार्थी हन्ति मेधासि देवी विदिता अखिल शास्त्र सारा दुर्गासि दुर्गभवसागर नौरसंगा श्री कैटभरदय कृतादिवासा गौरी त्वमेव शशिमौलकृता प्रतिष्ठा ईसत्सहा सममलं परिपूर्ण चन्द्र बिम्बानुकारी कनकोत्तमी कान्तिकान्तम् अत्यद्भुतं प्ररित मातरुषा तथापि वक्त्रं विलोक्य सहसा महिषासुरेण दृष्ट्वा तु देवी कुवितं भ्रुकुटी करालं मुद्यस्य शङ्ख सदृशा छवि अन्न सद्य प्राणान् ममो महिषास्तवतीव चित्रं गैर्जीव्यते हि कुपितान्धकदर्शनेन देवी प्रसीद परमा भवति भवाय सद्यो विनाशयसि को भवति कुलानि विज्ञातमेतदुनैव यदस्तमेतन्नीतं बलं सुविपुलं महिषासुरस्य ते सम्मता जनपदेषु धनिनां तेषां यशांसि न च सीदति धर्मवर्ग धन्यास्तैव नृतात्मवर्त्यधारा येषां सदा विधेयता भवति प्रसन्ना धर्माणि देवी सकलानि सदैव कर्म नित्यादृतं प्रतिदिनं सुकृते करोति स्वर्गं प्रयाति च ततो भवति प्रसादा लोकत्रयेऽपि फलदाननुदेनि देवि तेन दुर्गे स्मृता रसिवेति मशेष जन्तो स्वस्थै स्मृता मतिमतीव शुभं ददासि दारिद्र्य दुःख भयारिणिका त्वदन्या सर्वोपकारकरणाय सदार्धचित्ता एभिर्हतैर्जगदुपैते सुखं तथैते कुर्वन्तु नाम नरकाय शिराय पापं संग्रामं मृत्युमधिगम्य दिवं प्रयान्तो मत्वेति नुनमहितान्मिनि अंसि देवी दृष्ट्वैव किं न भवति प्रकरोति भस्मा सर्वासुरा नरेषु यात् प्रहिणोसि शस्त्रं लोकान् प्रयान्तो रिपवोऽपि हि शस्त्रपूता इत्थं मतिर्भवति ते शोभितेति शाब्दे खड्ग प्रभा निकरविस्फुरणैस्ततोग्रे शूलग्रकान्ति निवहेन दृशोऽसुराणां यन्नागता विलयमा सुमन्दिन्दुखण्ड योग्याननं तव विलोकयतां तदेतत् दुर्वृत्तभर्तशमनं तव देवि शीलं रूपं तथैतद्विचिन्तमतुल्यमन्यै वीर्यं च हन्त्रे हृतदेव पराक्रमाणां वैरी स्वपि प्रकटति दैवतया त्वयेथं केनोपमा भवति तेस्य पराक्रमस्य रूपं च शत्रुवय कार्यति हरिकुत्र चित्ते कृपा समरणेष्टुरतां च दृष्ट्वा त्वय्येव देवि वरदेवो न त्रयपि त्रैलोक्यमेतदखिलं रिपुनाशनेन त्रातं त्वया समरमूर्धनि तेऽपि हत्वा नीतादिपं रिपुगणा भवमप्यपास्तमस्माकमुन्मदसुरारिभवं नमस्ते शूलेनोपायिनो देवी पायि खड्गेन चाम्बिके घण्टासुनेन पायि चापजानि सुनेन च प्राच्यं रक्ष प्रतीचं च चण्डिके रक्ष दक्षिणे ब्राह्मणेनात्मशूलस्य उत्तरस्यां तदेश्वरे सौम्यानि यानि रूपाणि त्रैलोक्ये विचरन्ति ते यानि च घोराणि तैरक्ष्मांस्तथा भुवं खड्गशूलगदादीनि यानि चास्त्राणि तेऽम्बिके करबल्लभसङ्गीनि तैरक्ष्मांस्तथा भुवम् खड्गशूलगदादीनि यानि चास्त्राणि तेऽम्बिके करपल्लवसङ्गिनी तैरस्मान् रक्ष सर्वदा ऋषिरोवाच एवं स्तुता सुरैर्देवी कुसुमैर्नन्दनोद्भवे अर्चिता जगतां धात्री तथा गन्धानुलेपने भक्त्या समस्तैस्त्रिदशैर्धूपैस्तुधूपिता प्राह प्रसाद सुमुखी समस्तान् प्रणतान् सुरान् देव्यो उवाच ब्रियतां त्रितः सर्वे यदस्मत्त्व विवाञ्छितं देवा ऊचो भवत्या कृतं सर्वं न किञ्चिदवशिष्यते यदा यं नियत शत्रुरस्माकं महिषासुर यदि चापोरोदयस्त्व यस्माकं महेश्वरे संस्मृता संस्मृतं नो हिंसिता परमापद यस्समर्थस्तवेरेविस्त्वं शोष्यन्ते मलनाथसवित्यर्थे विवैर्धनधारादि सम्पदां वृद्धैस्मत्प्रसन्नाथं भविता सर्वदाम्बिके ऋषिरोवाच इति प्रसादिता देवैर्जगतोऽर्थे तथात्मना तथित्युक्ता भद्रकाली बहुवान्तर्हितानिपा इत्येतत् कथिता भूपसम्भूता सा यथा पुरा देवी देवशरीरेभ्यो जगत्त्रय हितैषिणी पुनश्च गौरीधिया स समुद्भूता यथा भवत् वदाय दुष्टदैत्यानां तथा शुम्भनिशुम्भयो रक्षणाय च लोकानां देवामुपकारिणी तच्छृणु समयाख्यातं यथावत् कथयामि ते ह्रीं ओम जय जय श्री मार्कण्डेय पुराणे श्रावणे देवी महात्म्ये चतुर्थोत्सव श्री जगदम्बार
ध्यानं नागादिस्वरिष्टरां फणिफाणो त्वं सोरुरत्नावली भास्वदेहलतां दिवाकरनिवां नेत्रत्रयोद्भासितां माला कुम्भकपालनीरजकरां चन्द्रार्धचूडां परां सर्वगैश्वरभैरवाङ्कनिलयां पद्मावतीं चिन्तये। ॐ ऋषिरुवाच इत्याकर्णवचो देव्या सदुतोमर्चपूरिता समाचष्ट समागम्य दैत्यराजाय विस्तरा तस्य दूतस्य तद्वाक्यकरणासुररार्थ सक्रोध प्रादित्यानम् अदीपं धूम्रलोचन हे धूम्रलोचनासु त्वं ससैन्ये परिवारिता तमानय बलादिष्टा केशाकर्षण विबलां तत्परित्राण कस्यद्यति उत्तिष्ठते परसन्तभ्यो मरो वापि अक्षगन्धर्वैव ऋषिरुवाच तेन ज्ञप्तस्ततः शीघ्रं सद्यत्यो धूम्रलोचनामृतस्य सहस्राणाम् असुराणां चतुरतं ययो स दृष्ट्वा तं ततो देवीं त्वयिनाचल संस्थितां जगतोचे प्रयाहिते मूलं सुमनिशुम्भयो न चित्प्रीत्याद्य भवति मद्भर्तारमुपश्यति ततो बलान्नयाम्ये स केशाकर्षण विह्वलां देव्यो वाच दैत्यास्वरेण प्रहितो बलवान् बलसंवृत बलान्नयसि मामेवं ततः किं ते करोम्यहं ऋषिरुवाच इत्युक्तः सुवेदावत्तामसुरो धूम्रलोचन ओङ्कारेणैव तं भस्म सा चकाराम्बिका तथा अथ क्रुद्धं सैन्यम् असुराणां तथाम्बिकां भवर्षसायकैस्तीक्ष्णैः तथा शक्तिपरस्वते ततो दूतसटकोपात् कृत्वा नादं सुभैरवं पपात सुरसेनायां सिंहो देव्या सवाहन कांश्चित् करप्रहारेण दैत्यनास्येन चापरम् आक्रम्य चादरेणान्यान् सजगान महासुरान् केशाश्चित् पाटयामास नखैकोष्ठानि केसरी तथा तलप्रहारेण शिरांसे कृतवान् पृथक् विच्छिन्न बाहु शिरसा कृतास्तेन तथा परे पपौ च रुधिरं कोष्ठादन्येषां दुतकेसराक्षणेन तद्बलं सर्वं चयनितं महात्मनः तेन केसरिणा देव्या वाहनेनातिकोपिना श्रुत्वा तमसुरं देव्या नियतं धूम्रलोचनं बलं चयितं कृष्णं देवी केसरिणा तथा चुकोपदैत्याधिपति शुम्भप्रस्फुरिताधर आज्ञापयामास चतौ चण्डमुण्डो मासरो ये चण्डये मुण्डबलिर्भवे परिवारितौ तत्र गच्छत गत्वा च सा समानीयतां लघु केशेष्वाकृष्य बद्ध्वा वा यदि वा संशयो युधि तदा शेषयुधे सर्वैर्विनिहन्यतां तस्यां हतायां दुष्टायां सिंहे च विनिपातिते शीघ्रमागम्यता बद्ध्वा गृहीत्वा तामथाम्बिकामुं ओम सप्तमोऽध्याय ध्यायेयं रत्नपीठे सुकलपठितं शृण्वतीं श्यामलाङ्गीं न्यस्तैकाङ्ग्रीं सयोजे शशिकलधरां वल्लकीं वादयन्तीं कल्लारबद्धमालां नियमितविलसच्चोलिकां रक्तवस्त्रां माताङ्गीं शङ्खपात्रां मधुरमधुपदां चित्रकोद्भासिबालाम् ओं ऋषिरुवाच आज्ञाप्तास्ते ततोदेत्य चण्डमुण्ड पुरोगमः चतुरङ्गबलोपेता यैरभ्युद्यतायुधा ददृश्यसे ततो देवीं सदा संव्यवस्थितां सिंहस्योपरि शैलेन्द्र शृंगे मातिकाञ्चने ते दृष्ट्वा तं समादातुम् उद्यमं चक्रुरुद्यता कृष्टचापसिधरास्तथान्यत समीपगात् ततः कोपं चकारोचे रम्यकान्तान् ऋन् प्रति कोपेन च स्या वदनम् असिवर्णम् अभूत् तदा भ्रुकुटिकुटिलस्तस्य ललाटफलकादृतं कालीकराल वदनं निष्क्रान्ता सिपासिन विचित्र खड्वाङ्गधरा नरमाला विभूषण द्वीपि चर्म परिधान शुष्कमांसातिवैर अति विस्तार वदना जिह्वाललन वेषणा निमग्न रक्तनयना नादपूरी तदिङ्मिका सावेगेन विपतिता घातयन्ति महासुरान् सैन्ये तत्र सुरारीणाम् अवक्षय तद्बलं पार्षणीग्राङ्कुशग्राह्यो युधकण्ठ समान्वितान् समादायिक हस्तेन मुखे चिच्चेपवारणं तथैव योधं तुरगै रथं सारथिना सा निक्षिप्य वक्त्रे दशनैर्सर्वयन्त्यति भैरवम् एकं जग्रा केशेषु ग्रीवायमाथ चापरं पादेन कम्य चैवान्यमुरसान्यमपोथयत् तैर्मुक्तानि च सहस्राणि मास्त्राणि तथा सुरै मुखेन जग्रारुषा दशनैर्मथितान्यपि बलीनां तद्बलं सर्वम् असुराणां दुरात्मनं ममार्धाभक्षय चाताडयत् तथा आसीनानि यथा केचित् खड्वाङ्गताडिता जग्मुर्विनाशमसुरा दन्तग्राभि यथास्तथा क्षणेन तद्बलं सर्वं सर्वमसुराणां निपातितं दृष्ट्वा चण्डो विदुद्रावं तं कालीमतिभीषणं सर्वर्षैर्भीमेर्विमाक्षितं महासुरं छादयामास चक्रैः मुण्डक्षिप्तैः सहस्र च तानि चक्राणि नेकानि विसमानानि तन्मुव बभुर्यथार्कमिम्बानि सुबहुनि घनोदरं ततो जासातिरुषं भीमं भैरवनादिनि कारीकरार वक्त्रान्त दुर्दर्श दशोन्नज्जला उत्थाय च महासिंहं देवी चण्डमदावत गृहीत्वा च सकेशसु शिरस्तेन सिनच्चिनत् अथ मुण्डो व्यधावता दृष्ट्वा चण्डं निपातितं तामप्या
पातयद् भूमौ सा खड्गाभियतामृषा तशेषं तथा सैन्यं दृष्ट्वा चण्ड निपातिन मुण्डं च सुमावीर्यदि सवेज भयातुरं शिरश्चण्डे च काली च गृहीत्वा मुण्डमेव च प्राह प्रचण्डटाः समिश्रमवेत्य चण्डिकां मया तवात्र प्रयितो चण्डमुण्ड महापशु युद्धयज्ञ स्वयं शुम्भ निशुम्भं च अनिशशिरिश्रुवाच तावनितो ततो दृष्ट्वा चण्डमुण्डो महासुरो उवाच कालीं कल्याणी ललितं चण्डिकावचः यस्मच्चण्डं च मुण्डं च गृहीत्वा त्वमुपागत तामुण्डेति ततो लोके देवी भविष्यति श्री जगदम्बार्पणमस्तु। जय जय श्री मार्कण्डेय पुराणे श्रावणिक मनोन्तरे देवी महात्म्ये सप्तमोत्सव श्री जगदम्बार्पणमस्तु। ओम अस्य श्री उत्तर चरित्रस्य रुद्र ऋषि मा सरस्वती देवता अनुष्टुप चंद भीमा शक्ति ब्राह्मणे बीजम सूर्यस्ततम सामवेद स्वरूपम श्री मा सरस्वती प्रत्यर्थे उत्तर पाठे विनियोगः। ओम नमः चण्डिकायै ध्यानम् घंटाशूलहलानि शंखमुशले चक्रम धनुषायकम् हस्ताब्जैर्दधतिं गणान्तविलसा चेतां सुतुल्य प्रभां गौरी देहसौन्दुभवां त्रिजगताम् आधारभूतां मां पूर्वामत्र सरस्वती मन्वजे शुम्भादिदैत्यार्दिनीम्। ओम क्लीं ऋषिरोवाच पुरा शुम्भ निशुम्भाभ्याम् असुराभ्यां सचीपते त्रैलोक्यं यज्ञभागस्य हृतामदबलाश्रया तावेव सूर्यतां तद्वन्धिकारं तथैदवम् कौवेरमत याम्यं च चक्रान्ते वरुणस्य च तावेव पवनर्धिं च चक्रतुर्वह्निकर्म च ततो देवमेने दुष्टभ्रष्टराज्याः पराजिताः हृताधिकारास्त्रिदशास्ताभ्यां सर्वे निराकृता मासुरमं तं देवी संस्मरत्य पराजितं तयास्माकौ रोदतो सपत्सु स्मिताखिला भवतं नाशयिष्यामि तत्क्षणात् परमापद इति कृत्वा मतिं देव इममन्तं नगस्सरं जग्मुस्तत्र ततो देवी विष्णुमाया प्रतुष्टुभो देवाऊचु नमो देवी माया देव्यै शिवाय शतनं नमः प्रकृतिभद्राय नियता प्रणतास्मतं रुद्राय नमो नित्याय गौरीधात्रै नमो नमः ज्योत्स्नाय चन्द्ररूपिण्यै सुखाय सततं नमः कल्याणे व्रतं विद्यै सिद्धै कुर्मो नमो नमः नैऋते भूऋते लक्ष्मी सर्वाणेते नमो नमः दुर्गाय दुर्गपाराय साराय सर्वकारिणी ज्ञाते तदेव कृष्णाय धूम्राय सततं नमः अतिसौम्याति रुद्राय नतास्तस्मै नमो नमो जगत्प्रयुक्ताय देव्यै कृत्यै नमो नमः या देवी सर्वभूतेषु विष्णुमायति शब्दिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु चेतनित्य विधीयते नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु बुद्धिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु निद्रारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु क्षुधारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु छायारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु शक्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु तृष्णारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु शान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु जातिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु लज्जारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु शान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु श्रद्धारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु कान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु लक्ष्मीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु वृत्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु स्मृतिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु दयारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु तुष्टिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु मातृरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु भ्रान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः इन्द्रियाणाम् अधिष्ठात्री भूतानां च अखिलेषु या भूतेषु सततं तस्यै व्याप्तिदेव्यै नमो नमः चितिरूपेण या कृष्णातमेतद्व्याप्य स्थिता जगत् नमस्तस्यै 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 नमो नमः स्तुतासुरै पूर्वम् अविष्ट संश्रया तथा सुरेन्द्रेण दिनेषु सेविता करोतु सा न शुभैतिरीश्वरी शुभानि भद्राणि विहन्तु चापद या साम्प्रतं चोद्धतदैत्यपितैरस्माभिरिषा च सुरैर्नमस्यते या च स्मिता तत्क्षणमेव अन्तिना सर्वापदो भक्तिविनं नमोर्तिभिः ऋषिरोवाच एवं स्तवादियुक्तानां देवानां तत्र पार्वती स्नातुमभ्याययो ये जानप्यान् प्रणन्दन सावृतान् सुरान् शुभ्रोर्भवति स्तूयते त्रका शरीरकोशतश्चास्यास्मुद्भूता प्रविच्छिवा स्तोत्रं ममैतत् क्रियते सुमदित्या निराकृते देवै समेतैः समरे निशुम्भेन पराजितैः शरीरकोशाद्यस्तस्य पार्वत्या निःसृताम्बिका कौशिकीति समस्तेषु ततो लोकेषु गीयते तस्यां विनिर्गतायां तो कृष्णाभूत्सापि पार्वती कालिकेति समाख्याता हिमाचल कृताश्रया ततोऽम्बिका परं रूपं बिभ्राण सुमनोहर ददर्श चण्डमुण्डस्य भृत्य शुम्भनिशुम्भयो ताभ्यां शुम्भाय चाख्याता अतीव सुमनोहरा काप्यस्ते श्रीमहाराज भासयन्ति हिमाचलं नैव ताद्रे क्वचिद्रूपं दृष्टं केनचिदुत्तमं ज्ञायतां काप्यसौ देवी
गृहतां च सुरेश्वर स्त्रीरत्नमतिरे चार्वङ्गी द्योतयन्ति दिशस्तुतात् सातो तिष्ठन्ति दैत्येन्द्र तां भवान् द्रष्टुमर्हति यानि रत्नानि मणयो गजस्वादिनि वै प्रभो त्रैलोक्य समस्तानि साम्प्रतं भान्ति ते गृहे ऐरावत समानितो गजरत्नं पुरन्दरात् पारिजाततरुस्सायं तथैव उच्चैस्रवाहय विमानहंस संयुक्तमेतत्तिष्ठति तेङ्गणे गणरत्नभूतमिहानित यदसिद्वेदसोद्भुतं निधिरे समापद्म समानीतो धनेश्वर किञ्जल्किनीं ददौ चाब्दि मालमम्लान पङ्कजं छत्रं ते वरुणं गे काञ्चन स्रावतिष्ठति तथा यं स्यन्दनवरो यपुरासीत् प्रजापति मृत्योरुत्क्रान्तिदा नाम शक्तिरिषा त्वया हृता पाशसलिलराजस्थ भातुस्तव परे गृहे निशम्भस्याब्जि जातस्थ समस्ता रत्नजातय वह्निरपि ददौ तुभ्यमग्निशौचे च वाससे एवं दैत्येन्द्र रत्नानि समस्तान्यहृतानि ते स्त्रीरत्नमेष कल्याणि त्वया कस्मान्न गृह्यते ऋषिरुवाच निशम्येति वच शुम्भ सतदा चण्डमुण्डयो प्रेषयामास सुग्रीवं दूतं दिव्यमासुरम् इति चेति च वक्तव्या सा गत्वा वचनान् मम यथा चाभ्येति सम्प्रेत्य तथा कार्यं त्वया लघु स तत्र गत्वा यत्रास्ते शैलदेशति शोभने सा देवी तां तथा प्राहस् लक्षणं मधुरया गिरा दूतो वाच देवी दैत्यस्वर शुम्भस्त्रैलोक्य परमेश्वर दूतोऽहं प्रेषितस्तेन त्वत्सकाशमि आगत अभ्याहताख्य सर्वासु य सदा देवयोनिषु निर्जिताखिल दैत्यारि सयदाः शृणु सतत मम त्रैलोक्यमखिलं मम देवावसानुगायक भागानां सर्वानुपश्नामि पृथक् पृथक् त्रैलोक्यरत्नानि मम वसान्यसे सता तथैव गजरत्नं च हृत्वा देवेन्द्रवाहनं शिरोदमनोद्भूतम् अश्वरत्नं मम मरै उच्चैस्रव ससंज्ञं तत् प्राणिपत्या समर्पितं यानि चान्यानि देवेषु गन्धर्वेषु रगेषु च रत्नभूतानि भूतानि तानि मय्येव शोभने स्त्रीरत्नभूतं तं देवी लोके मन्यामहे वयं सा त्वमस्मनुपागच्छ यतो रत्नभुजो वयं मां ममानुजं वापि निशम्भामुरुविक्रमं भजत्वं चञ्चलापाङ्गी रत्नभूतासि वै यथा परमेश्वरमुतलं प्राप्स्यते मत्परिग्रहात् एतद्बुद्ध्या समालोच्य मत्परिग्रहतां व्रज ऋषिरुवाच इत्युक्ता सा तदा देवी गम्भीरान्तस्मिता जगो दुर्गा भवति भद्रा यदेयं धार्यते जगद्देव्य उवाच सत्यमुक् तम त्वया नात्र मिथ्या किंचित् त्वयोदितं त्रैलोक्याधिपति शुम्भ निशुम्भ स्थापिताद्रि च किं त्वत्र यत् प्रतिज्ञातं मिथ्या तत् क्रियते करण सूर्यतामल्पबुद्धित्वा प्रतिज्ञाया कृता पुरा यो मां जयति संग्रामे यो मे दर्पं व्यपवाति यो मे प्रतिबलो लोके समवर्ता भविष्यति तदा गच्छतु शुम्भोऽत्र निशुम्भ वामासुर मां जित्वा किं चिरणेरात्र पाणिं गृह्णातु मे लघु दूतो वाचावलिप्तासि मयुवं तं देवी ब्रूहि ममाग्रत त्रैलोक्ये कपुमान् तिष्ठेदग्रे शुम्भ निशुम्भयो अन्येषां अपि दैत्यानां सर्वे देवा न वयोदे तिष्ठन्ति सम्मुखे देवी किं पुनस्त्रे त्वमेकिका इन्द्राद्या सकला देवास्तस्तुर्येषां न संयुगे सम्मदीनं कथं तेषां स्त्रीवैयासि सम्मुखं सा त्वं गच्छ मयैवोक्ता पार्श्वं शुम्भ निशुम्भयो केशाकर्षण निर्दूता गौरवमागमिष्यसि देव्योवाच एवमेतद्बलि शुम्भ निशुम्भस्तातिवीर्यमां किं करोमि प्रतिज्ञामि यदनालोचिता पुरा स त्वं गच्छ मयोक्तं ते यदि तत्सर्वमादृता तदा चक्ष्वा सुरेन्द्राय सचयुक्तं करोतु तत् ओम स्वस्ति श्री मार्कंडे पुराणे श्रावणिक मनंतरे देवी महात्म्ये पंचमोत्सव श्री जगदम्बार्पणमस्तु अध्यायः ओम बंधु काकांचनिवं रुचिराक्षमालां पाशांकुशौ च वरदां निजबाहुधन्ये बिभ्राणमिन्दु सकलवर्णं त्रिनेत्राम्बकर्धाम्बिके समनिशं वपुराश्रयामि राज उवाच विचित्रमिदमाख्यातं भगवन् भवता मम देव्या सरितमाहात्म्यं रक्तबीजवदाश्रितं भूयस्य साम्यहं श्रोतुं रक्तबीजे निपातिते चकार शुम्भ यत्कर्म निशुम्भस्तातिकोपन ऋषिरुवाच चकार कोपमतुलं रक्तबीजे निपातिते शुम्भसुरो निशुम्भस्य अतिशन्येषु चापि अन्यमानं महासैन्यं विलोक्य मर्समुद्वाम् अभ्यधावन् निशुम्भोऽथ मुखया सुरसेनया तस्याकृतस्तथा पृष्ठे पार्श्वयस्य महासुर सन्दष्टौष्ठपुटा क्रुद्धा हन्तुं देवीमुपाययो आजगाम महावीर्य शुम्भोऽपि स्वबलैर्वृतः निहन्तुं चण्डिका कोपात् कृत्वा युद्धं तु मातृभिः ततो युद्धमसीमतीवासी देव्या शुम्भ निशुम्भयो सरवर्षमति उग्रं मेघयोरिव वर्षतो चिच्छेदांस्तांस्तरास्ताभ्यां चण्डिका स्वरोत्करैः ताडयामास
सर्वांगेषु शस्त्रौघैरसुरेश्वरौ निशुम्भो निशितं खड्गं चर्मचादाय सुप्रभं अताडयन् मूर्तिं सिंहं देव्या वाहनमुत्तमं ताडिते वाहने देवी छुरप्रेणासिमुत्तमं निशुम्भस्यासु चिच्छेद चर्मचाप्यश्च चन्द्रकं चिन्ने चर्मणि खड्गे च शक्तिं चिच्चे वसोऽसुरा तामप्यस्य तुजा चक्रे चक्रेणा विमुखागतं गोपात्मा तो निशुम्भोता शूलं जग्रहदानव आयतं मुष्टिपातेन देवी चचापचूर्णयत् अविद्यात गतं सोऽपि चिच्छेप चण्डिकां प्रति चापि सापि देव्या त्रिशूलेन भिन्नाभस्मतमागत तत परशु हस्तं तमायान्तं दैत्यपुङ्गवम् आहत्य देवी बाणौ गैरपातयत भूतले तस्मिन् निपातिते भूमौ निशुम्भे भीमविक्रमे भ्रातर्यतीव संकृत प्रययो हन्तु अम्बिकां स तथास्त्युच्चैर्गृहीता परमायुधे भुजैरष्टभिलतुरैर्व्यपसे सम्भवो नव तमायन्तं समालोक्य देवी शङ्खमवादयत् या शब्दं चापि धनुश्चाकारातेव दुस्सां पूरयामास ककुभो निजघण्टा स्वनेन च समस्तदैत्यसैन्यानां तेजोवत विधायिन ततः सिंहमानादेस्त्यादिदेव ममामदे पूरयामास गगनं गां तथैव दिशो दश ततः काली समुत्पत्य गगनक्ष्मामताडयत् कराभ्यां तन्निनादेन प्राक्षणास्ते तिरोहिता अट्टाटः समशिवं शिवदूती चकारः तै शब्दैरसरास्त्रेषु शुम्भकोपं परं ययो दुरात्मा तिष्ठ तिष्ठति व्याजहारं विकायदा तदा जयेत भेतं देवैराकाश संस्थिते शुम्भेनागते या शक्तिर्मुक्ता ज्वालाति भीषणा आयन्ति वन्यकूटभासा निरस्ता महोल्कया सिंहनादेन शुम्भस्य व्याप्तलोकत्रयं तरां निर्गातनि स्वनो घोरो जितवान् वनीपते शुम्भमुक्ताञ्छरान् देवी शुम्भस्तत्प्रहिताञ्छरान् चिच्छेद स्वशरैरुग्रे शतशोत सहस्रश ततः सा चण्डिका कृत्वा शूलेनाभिजगानतं स तदाभिहतो भूमौ मूर्छितो निपपातः ततो निशुम्भ सम्प्राप्य चेतनामात्तकार्मुक आजगान सरे देवीं कालीं केसरिणा तथा पुनश्च कृत्वा बाहुना महितं जनुजेश्वर चक्रायुधेन छितितः साजयामास चण्डिकां ततो भगवते क्रुद्धा दुर्गा दुर्गार्तिनाशिनी चित्ते दत्तानि चक्राणि स्वशरैः सायकांस्तदान् ततो निशुम्भ वेगेन गतमादाय चण्डिकाम् अभिधावत वै हन्तुं दैत्यसेना समावृतः तस्यापतत एवासु गदां चिच्छेप चण्डिकां खड्गेन सितधारेण ततः शूलं समादते शूलास्तं समायान्तं निशुम्भ ममरार्दनं हृदि बिभ्यात विशूलेन वेगविद्येन चण्डिका भिन्नस्य तस्य शूलेन हृदयान्नि श्रुतोपर महाबलो महावीर्यस्तिष्ठति पुरुषो वदन् तस्य निष्क्रामतो देवी प्रहस्य सोनवत्ततः शिरस्थितेन खड्गेन ततो सावपतद्भुवि ततः सिंहस्तथा दोग्रं द्रष्टाशूर्ण शिरोधरान् असुरांस्तथा काली शिवदूती तथा परान् कौमारी शक्ति निर्भिन्ना केशुन्नेश्वर महासुर ब्राह्मणी मंत्रमुपूतेन तोयेनान्य निराकृता माहेश्वरी त्रिशूलेन भिन्नापेतुस्तथा परे वाराहे तुण्डघातेन केचिच्चरणे चूर्णी कृता भुवि खण्डं खण्डं च चक्रेण वैष्णवा दानवा कृता वज्रेण च इन्द्रियस्ताग्र विमुक्तेन तथा परे केचिन् द्विनेसुरासुरा केचिन्नष्टा महावत् भक्षितास्ता परे काली शिवदूती मृगाधिपे ओम जय जय श्री मार्कण्डेय पुराणे श्रावणिक वनंतर देवीमात्मे सत्या सन्तु यजमानस्य कामाः चिन्तित मनोरथ सिद्धिरस्तु संकल्प सिद्धिरस्तु। ओम अरुणां करुणातरंगिताक्षिं धृतपाशाङ्कुशबाणचापहस्तमणिमादिविरावृतामयुगैरमित्य विवावै भवानीं ओम ऋषिरोवाच चण्डे च नियते दैत्य मुण्डे च विनिपाति बहुलेषु सन्न्येषु चैतेष्व सुरेश्वर ततकोपपराधीना तीता शुम्भ प्रतापनोद्यगं सर्वसैन्यानां दैत्यनामादिदेशा अद्य सर्वबलैर्दैत्य षडशीति हृदायुध कम्बुना चतुशीति निर्यान्तु सबलैर्विता कोटिवीर्याणि पञ्चाशदसुराणां कुलानि वै शतं कुलानि धौम्राणां निर्गच्छन्तु ममाज्ञया कालदौरि दामोर्या कालकेयस्तदासुरा युद्धाय स निर्यान्तो आज्ञया त्वरिता मम इत्याज्ञाप्य सुरपतिः शुम्भो भैरवनाशन निर्जगाम महासैन्य सहस्रैर्बहुर्वृतः आयन्तं चण्डिका दृष्टा तत्सैन्यमतिभीषणं ज्वासने पूरयामास धरणी गगनान्तरं ततः सिंहमानादमतीव कृतवान् नृप घण्टास्वनेन तन्नाद अम्बिका चोपब्रह्म धनुर्जा सिंहघण्टानां नादपुरी ततिङ्मुखा निनादे भीषणे काली जिज्ञे विस्तारितानन तं निनादमुपसृत्य दैत्यसैन्य चतुर्दिशं देवी सिंहस्तथा काली सर्वसे परिवारिता
एतस्मिन्नन्तरे भुवा विनाशाय सुरद्देशां भवाय अमरसिंहानाम् अतिवीर्य बलान्विता ब्रह्मेशा गुहा विष्णुनाम तथेन्द्रस्य शक्तय शरीरेभ्यो विनिष्क्रम्य तद्रूपैश्चण्डिकां यशदेवसे यद्रूपं यथा भूषणवाहनं तद्देव तच्छक्ति रक्षुरान् युद्धमाय हंसविक्रमं हंसयुक्त विमानाग्रे साक्षसूत्रकमण्डलो आयत ब्राह्मण शक्तिर्ब्राह्मणी सविधीयते माहेश्वरी वृषारूढा त्रिशूला वरधारिणी मायवलया प्राप्त चन्द्ररेखा विभूषण कौमारी शक्ति हस्ता च मयूर वरवाहन योद्धुमभ्याययो दैत्यमाम्बिकां गुहरूपिणी तथैव वैष्णवी शक्तिर्गरुडोपरि संस्थिता शङ्खचक्र गदा सारंग खड्गस्था विपाय यज्ञ वाराहमतुलं रूपं या बिभ्रतो हरे शक्ति साप्यायो तत्र वाराये विभ्रति तनुं नारसिंह नृसिंहस्य विभ्रति सदृशं वपु प्राप्ता तत्र सटाक्षेप क्षिप्त नक्षत्र सम्मति वज्रस्था तथैवेन्द्री गजराजो परिस्थिता प्राप्त सहस्र नयना यथा शक्रस्तथैव च तथा परिवृतास्ते वीरिशानो देवशक्तिवे अन्यन्त्यामसुरा शीघ्रं मम प्रत्याह चण्डिकां ततो देवी शरीरातो विनिष्क्रान्ता भीषण चण्डिका शक्तिरत्युग्रा शिवा सत निनादिनी सा च धूम्र जटिल पराजिता दूतं तं गच्छ भगवान् सुन्सुम निशुभयो ब्रूहि सुमं निशुम्भं च दानवावति गर्वितौ ये चान्ये दानवास्तत्रायिताय समुपस्थितौ त्रैलोक्यमिन्द्र लभतां देवसन्त अविर्भुजायूयं प्रयात पाताल यदि जीवितुमिच्छता बलाबलेत् पादतस्य बन्धो युद्धकाङ्क्षिण तथा गच्छत तृप्यन्तु मत्स्यापि शिवेन वा यतो नु युक्तदोत्तेन तया देव्या शिवस्वयं शिवदूते लोकस्मिंस्ततः साक्षातिमागत तेऽपि श्रुत्वा वचो देव्या सर्वख्यातं महासरम् अमरसापुरिता जग्मुर्कात्यायनी यत्र कात्यायनी स्थिता तथा प्रथम विभाग्रे सरसकृष्टिविष्टिवि ववर्षदुर्दतामर्षास्तां मम देवी ममरारय साचतान् पैतासेन बाणशूल शक्ति परस्वदान् चिच्छेद लीलया धात धनुर्मुक्तैर्महेश्वरी तस्याकृतस्तथा काली शूलपात विदारितान् खट्वाङ्गपोते ताश्चारेन् कुर्वन्ति व्यच्चरत् तदा कमण्डलो जलाक्षेपापात वीर्यान् अतोजस ब्राह्मणी चाकर्णनी येन स्म धावति माहेश्वरी त्रिशूलेन तथा चक्रेण वैष्णवी दैत्यं जगन कौमारी तथा शक्त्यतिकोपन ऐन्द्रिकुलिसपातेन शतसो दैत्यदानवा पेतुर्विदारिता पृथ्वा रुधिरौघ प्रवर्तिनी तुण्डा प्रहार विध्वंसा द्रष्टग्रक्ष तवक्षस वाराहमूर्त्या निपतश्चक्रेण च विदारिता नखैर्विदारिता सान्यान् भक्षयन्ति महासुरान् नारसिंही चचारद नादपूर्ण दिगम्बराट चण्डाट शैरसुरा शिवदूत्या मृदुसिता पेतु पृथिव्यां पतिता सा चखादात सातदा इति मातृगणं कूर्दं मर्दयन्त महासुरं दृष्ट्वा विपायैर्विविधैर्नेसुरदेवा सैनिका पलायन् परान् दृष्ट्वा दैत्यन्मातृगणार्दिता युद्धमभ्याय गुरुद्ध रक्तबीज महासुर रक्तबिन्दुर्यथा भूमपत शरीरत समुत्पतति मेन्दियं तत्प्रमाणस्तदासुरा युधे स गदापाणिरेन्द्र शक्ति महासुरा ततश्चन्द्र सुभद्रेण रक्तबीज मताडय कुलिसेना तस्य सुभौसुस्राप शोणितं समुतस्तुस्ततो योधास्तद्रूपस्तत्पराक्रमः यावन्त पतितस्तस्य शरीरात् रक्तबिन्दव तावन्त पुरुषा जातस्तद्वीर्यबलविक्रम ते चापि दुस्तत्र पुरुषा रक्तसम्भवा समं मातृवीरत्युग्र शस्त्रपातातिभीषण पुनश्च वज्रपातेन क्षतमस्य शिरो यदा ववाह रक्तं पुरुषास्ततो जाता सहस्रश वैष्णवी समरे चैनं चक्रेण विजगान गतया तटयामास ऐन्द्रितमसुरेश्वरम् वैष्णवी चक्रभिन्नस्य रुद्रस्य संभवे सहस्रो जगद्व्याप्त तत्प्रमाणे महासुरे सत्या जगान कौमारी वारायी च तथा माहेश्वरी त्रिशूलेन रक्तबीजं महासुरं स चापि गतया दैत्य सर्वैव हनत्पृथक् मातृकोपसमाविष्टो रक्तबीज महासुर तस्य तस्य बहुधा शक्तिशूल दुर्विर्भुवि पपात यो वै रक्तो गस्तेन सञ्छतसोऽसुरः तैस्सासुरश्रीक्षम्भूतैरसुरैः सकलं जगत् व्याप्तमासे ततो देवा भयमाजग्मुरुत्तमं तान् भीषणान् शूरान् दृष्ट्वा चण्डी प्राहसात्तर उवाच कालीं चामुण्डे विस्तीर्णं मदनं गुरु मच्छस्त्रपादसम्भूतान् रक्तबिन्दून् महासुरान् रक्तबिन्दुपति प्रतिच्छत्वं वक्रेणानेन वेगिना भक्षयन्ति चरण तदुत्पन्नन् महासुरान् एवमेष क्षयं दैत्य क्षीण रक्तो गमिष्यसि भक्षमाणस्त्वया चोग्रा नच्युत्पश्यन्ति चापरे इत्युक्तां
ततो देवी त्वयिनाचलम् देवी शूलेन विजगानतं मुखे काली जगृह्य रक्तबीज सशोणितं ततो साव जगन्नाथ गदया तत्र चण्डिकां न चास्यावेदनं चक्रे गदा पातुल्पिकामपि तस्य देहातु वसुस्राव शोणितं यतस्ततस्त्वदक्रेण सामुण्डा सम्प्रतिच्छति मुखे समुद्गता यस्य रक्तपातं महासुरा तांश्चखादाथ चामुण्डा पपौ तस्य च शोणितं देवी शूलेन वज्रेण वाणेरसि विरिष्टिभिः जगान रक्तबीजं तं चामुण्डा पितशोणितं सपवातमयि पृष्ठे शस्त्रसंग समात निरस्तसमयि पाल रक्तबीजो महासुर ततस्ते हर्षमतुलमपुस्त्रिदशा नृप तेषां मातृगणो जातो निनार्द श्रीं मतो ददज ओम श्री जय जय श्री मार्कण्डेय पुराणे श्रावणिक वनन्तरि देवी महात्म्य अष्टमोत्सव श्री जगदम्बार्पणमस्तु। दशमोऽध्यायः उपतप्त हेमरुचिरां रविचन्द्रवह्नि नेत्रां धनुसरहिताङ्कुशपाशशूलं रम्भैर्भुजैः सदतीं शिवशक्तिरूपां कामेश्वरी हृदि व्रजामि दितेन्दुलेखां ऋषिरोवाच निशुम्भं नियतं दृष्ट्वा भ्रातरं प्राणसंहितान्यमालं बलं चैव शुम्भक्रोधो ब्रवीदजा बलावदे पादुष्टे त्वं मा दुर्गे गर्वमावन्यसाम्बलमाश्रित्य युध्यसे यतिमानिनि देव्योवाच एकैवां जगत्यत्र द्वितीयकाममापर पश्येतां दुष्टमय्येव विसन्त्यमद्विभूतया तथा समस्ता देव्यो ब्राह्मणे प्रमुखालय तस्यास्तेभ्यस्तनो जग्मुरेकेवासि तदाम्बिका देव्योवाच अम्बेवोत्यभववीर्यरूपे यदस्थिता तं तत् समृद्धं मयैकैव तिष्ठाम्याजौ स्थिरो भव ऋषिरोवाच ततः प्रववृते युद्धं देव्या शुम्भश्चोभयो पश्यतां सर्वदेवानासुराणां च दारुणं तरवर्षैषितैः शस्त्रैस्तथाश्चैव दारुणैः तर्युद्धमद्भूय सर्वलोकभयं कर्य देव्यान्यस्त्राणि सततो मुमुचैन्यथाम्बिकां भवञ्जतानि दैत्यन्द्रस्तत्प्रतिघातकर्ति विमुक्तानि तेन शस्त्राणि दिव्यानि परमेश्वरि भवञ्जलिलैवोग्रहुङ्कारो चरणादिपि ततः सतैर्देवी माच्छादयत सोऽसुर सापे तत्कुपिता देवी धनुश्चिच्छेदतेषुभिः छिन्ने धनुषि दैत्येन्द्रस्तथा शक्तिमथा ददे चिच्छेद देवी चक्रेण तामप्यस्करे स्थितं ततः खड्गमुपादाय शतचन्द्रं च भानुव्यधावतं देवी खदित्यनामधिपेश्वर तस्य पतदेवासु खड्गं चिच्छेव चण्डिकां धनुर्मुक्तशितैवाणे चर्मचार्ककरामलम् अतः स्वतदादित्य छिन्नधन्वाभिसारति जग्रामुद्गरं घोरमम्बिकानि धनोद्यत चित्तेदास्पतस्तस्य मुद्गरं निश्चितैश्वरे तदापि शिवदावता मुष्टिमुद्यमवेगं स मुष्टिपातयामस हृदयदैत्यपुङ्गव देव्यास्तं चापि सा देवी तलेनो रसताडय तलप्रारभ्यत निबपातमयि स दैत्यराजसा सा पुनरेव ततोत्थिता उत्पत्य परिगिरोच्चरे देवीं गगनमास्थिता तत्रापि सा निराधार युधितेन चण्डिका नियुधखेतदादित्य चण्डिका च परस्वरं चक्रत प्रथमं सिद्धि मुनिविस्मयकारकं ततो नियुधशुचिरं कृत्वा तेनाम्बिका सा उत्पात्य भ्रापयामास चिच्छेबधरणीतरे सचित्तधरणीं पाप मुष्टिमुद्यमवेगदभ्यधावत दुष्टं चण्डिका निधनेच्छया तमायान्तं ततो देवी सर्वदैत्यजनेश्वरं जगत्यं पातयामास भिन्त्वा शूलेन वत्ससि स गतासुपपातोर्भ्यं देवी शूलाग्रभिक्षता चालन् सकलान् पृथ्वीं साधिव सपर्वत ततः प्रसन्न मखिलं हते तस्मिन् दुरात्मनि जगस्वस्थमति वाप निर्मलं च भवन्नौ तथा मेघशुल्काये प्रागस्ते समं ययो सरितो मार्गवाहिन्यस्तथा संस्तत्र पातिते ततो देवगणा सर्वे हर्ष निर्भरमानस भवोर्नियते तस्मिन् गन्धर्वललितं जगो अबाधयस्तथैवान्यनित चाप्सरोगण पुण्यस्तदवाता सुप्रबोधुवाक् बुद्धिवाकर जजसाग्न शान्ता शान्तादिग्जनिशस्सना शान्तिकर्मणि ओम जय जय श्री मार्कण्डेय पुराणे श्रावणिक वनन्तरि देवी महात्म्ये दशमोत्सव श्री जगदम्बार्पणमस्तु। एकादशोऽध्यायः ध्यानं बालरविद्युतिमिन्दुकिरीटं तुङ्गकुजं नयनत्रयितं स्मेरमुखिं वरदाङ्कुशपाशां भीतिकरं प्रवजे भुवने स्वयं ऋषिरोवाच देव्याते तत्मा सुरेन्द्रचन्द्रासुरावन्निपुरोगणस्तां कात्यायनीं तोष्टवरिष्ठलाभात् विकासी वक्त्राज विकासितासा देवी प्रपन्नार्ति हरे प्रसीद प्रसीद मातर जगतोऽखिलस्य प्रसीद विश्वेश्वरी पाहि विश्वं तमीश्वरी देवी चराचरस्य आधारभूता जगतस्त्वमेकमयि स्वरूपेण यतस्थिता अपं स्वरूपस्थिता त्वयेतदाप्यते कृष्णमल्लङ्गवीर्यत्वं वैष्णवी शक्तिरनन्तवीर्या विश्वस्य बीजं परमासि माया सम्मोहितं देवी समस्तमेतत्त्वं वै प्रसन्ना विमुक्ति हेतु विद्या समस्तस्तव देवी वेदा स्त्रिया सकला जगत्सु त्वयि पुरितं वयति कास्तस्तु तप्य पराभक्ति सर्वभूता यदा देवी सर्वमुक्तिप्रदा स्वर्गमुक्तिप्रदायिनी तं सुधातु तयिकाव भवन्तु परमुक्ते सर्वस्य बुद्धिरूपेण जनस्य स्वर्गापवर देवी नारायणी नमस्ते कला काष्ठादिरूपेण परिणाम प्रदे विश्वस्य परक्त शक्ति नारायणी नमस्ते सर्वमंगल मंगल्य शिवे सर्वार्थ साधिके शरण्ये त्र्यंबके गौरी नारायणी नमस्ते षष्ठी विनाशा
स्थानं शक्ति भूते सनातनी गुणश्रय गुणमयी नारायणी नमस्तुते शरणागते दीनार्थ परित्राण परायणे सर्वशार्थे देवी नारायणी नमस्तुते अंशयुक्त विमानास्ते ब्रह्मांडी रूपधारी को संवेचरिके देवी नारायणी नमस्ते त्रिशूल चंद्रायुधरे मा वृषभवाहिनी नाम माहेश्वरी स्वरूपेण नारायणी नमस्तुते मयूर कुक्कुट प्रतिमा शक्तिधरे कौमारी रूपवस्थाने नारायणी नमस्ते शंख चक्र गदा सारंग ग्रहित परमायुधे प्रसिद्ध वैष्णवी नारायणी नमस्तुते गृहीतो ग्रहमा सक्रोद्रट सुंदर वारा रूपिणी शिवे नारायणी नमस्ते नृसिंह रूपेण ग्रहण अंत्योदत्यान कृतोद्यमे त्रैलोक्य त्राण सहित नारायणी किरीटिनी महासहस्र नयन व्रत प्राण चंद्री नारायणी नमस्ते शिवदूति स्वरूपेण अतदित्यमाल घोर रूपे मारवे नारायणी नमस्ते दष्टाकर लवनन सिनुमा विभूषणे चामुंड मुंडमतिनी नारायणी नमस्ते लक्ष्मी लज्जे महाविद्य सर्ते पुष्टि स्वदे ध्रुवे रात्रि महाविद्य नारायणी नमस्ते मेदेश्वर देवरे भूति भावरवि तामसी नियतम प्रसिद्धे से नारायणी न सर्व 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 सर्वशक्ति जन भव्यस्त्रायिनो देवी दुर्गे देवी नमस्ते एतद्देवतनं सोमेलोचन त्रयविद्या पातुन सर्वविद्य कात्यायनी नमस्ते ज्वालाकरालमतिक्रमस्य ससुरसुदनं त्रिशूलं पातुनो भीतिर्भद्रकाली नमस्ते इनस्थिते तेजांसे स्वनया प्रिया जगसागंडा पातुनो देवी पाप्यभ्यो न सुतानि वासुराश्री गोसा पंक चर्चितस्तु करज्ज्वल शुंभाय खड्ग चंडिकेतं नताभयं रोगान शेषान पां चित्तुष्टारुष्टादु कामं सकलान विजन्तोमाश्रितानन्न नराणां तोमाश्रिताय श्रद्धां प्रयन्ति एतत्कृतं यत्कदं तयद्धर्मदेशमाश्ररूपैरनगो दात्ममूर्तिं कृत्वं तत्प्रकृतिकान्य विद्यासु शास्त्र विवेकादिव्य सदेषु अकैचका तदन्यममतो गर्तेति मन्दकारे विभ्रामये तदतीव चेतीव विश्वं रक्षांसि यत्र गविशासनागा यत्र रथसबलानि यत्र धावनलो यत्र तथाप्ति तत्र स्थितं परिमास विश्वं विश्वसरितं परिमास विश्वं विश्वात्मिका धारयसीति विश्वं विश्वसवन्द्या भवति भवन्ति विश्वश्रये त्वयि भक्तिनामा देवी प्रसीद परिपालय नो रिवितेर् नित्यं यथा सुरावदादन्नैव साध्यने पापानि सर्वजनं प्रसमं नयासु उत्पाकपावचं महोपसर्गान् प्रणतानां प्रसिद्धतं विश्वार्थी हरि त्रैलोक्यसिनामिटे लोकानां वरदां देव्यो वाच वरदामुसुरगणा वरं यन्मानसे सततं मृडपरेचामि जगतामुपकारं देवाऊच सर्ववादवसनं त्रैलोक्यसखिलस्य एवमेव तया कार्यमस्मद्वैरि विनाशनं देव्यो वाच वैवस्वतरे प्राष्टाविंशतितं ये शुम्भ निशुम्भ चैवान्यव्युत्पत्स्यते नन्दगोपगिरियतय सदा गर्भसम्भवतः नासिन्याम् इन्द्याचलनिवासिनी पुनरपितिरोत्रेण रूपेण पृथिवीदावतिरि अनिचमि विप्रचितांस्तदान भक्षयन्तास्तानुग्रान् विप्रचितन्माचरक्तदन्तभवेन्दानिमि कुसुमपम ततो मां देवता स्वर्गे मर्त्यलोके च मानवास्त्वान्तविहारे सन्ति सततं रक्तदन्तिका भूय सततवार्चिक्यमनं विष्टामनं विषे मुनिभिः संसदा भूमौ सम्मिश्यामि योनिजा ततः सतेन नेत्राणि निरीक्षिष्यामि यन्मुनिं कीर्तयिष्यन्ति मनुजा सदाक्षिमिति मां ततो मम लोकमात्मदेव समुदये वरिष्यामीश्वर साकैराविष्टे प्राणधारके शाकम्भरिति विख्यातं तदा यस्यं भुवि तत्रैव च वदिष्यामि दुर्गमाख्यं मासरं दुर्गादेवीति विख्यातं तन्मे नाम भविष्यति पुनस्सां यदा भीमं रूपं कृत्वा हिमाचले रक्षांसि भक्षयिष्यामि मुनीनां त्राणकारणा तदा मां मुनयः सर्वे स्तोत्सन्त्या नम्रमूर्तय भीमादेवीति विख्यातं तन्मे नाम भविष्यति यदा त्रैलोक्यमाबादं करिष्यति तदाहं ब्राह्मणरूपं कृत्वा संख्ये षट्पदं त्रैलोक्यस्य हितार्थाय वदिष्यामि महासुरं ब्राह्मरीति च मां लोकस्तदा शोष्यन्ति सर्वदा इत्थं यदा दानवोत्था भविष्यति तदा तदावतिर्यामि करिष्यामि हरिशक्षयं जयसि मार्कण्डेयपुराणे श्रावणिकवनन्तरे देवीमात्मे एकादशोत्सव श्रीजगदम्बार्पणमस्तु द्वादशोऽध्याय ओं विद्योदाम समप्रभा मृगपति स्कन्धस्थितां भीषणां कन्याभिकरबालकेटविलसद्धस्ता विरासेवितां हस्तैः सग्रगदासिकेटपिशिकां स्थापं गुणं तर्जनीं बिभ्राणमनलात्मिकां सजतां दुर्गां त्रिनेत्रां भजे ओं देव्यो वाच एभिस्तवैः समां नित्यं स्तोष्यते य समाहिता तस्यां सकलां बाधं नाशयिष्याम्य संशय बन्धुकैटभनाशं च महिषासुरघातनं कीर्तयसि एतद्वदं शुम्भ निशुम्भय अष्टम्या चतुर्दश्यां नवम्यां चैकचेत श्रोष्यन्ति चैव भक्त्या मम मात्म्यमुत न तेषां दुष्कृत किञ्चित् दुष्कृतोऽथ न चावद भविष्यति न दारिद्र्यं न चैवेष्टभियोजनं शत्रुतो न भयं तस्य दशतो व न राजत न शस्त्रा न लतो योगात् कदाचित् सम्भविष्यति तस्मान् ममेत मातं पठितव्य समाहिते श्रोतव्यं च सदा भक्त्या वरं स्वस्तायमित उपसर्ग न शेषास्तु महामारी समुद्भवं तथा त्रिविधमुत्पातम् आत्मं शयन् यत्र तत्पठ्यते सम्यक् नित्यमायतने मनः सदा न तद्विमोक्ष्यामि सान्निध्यं तत्र मे स्थितं बलिप्रदाने पूजायाम् अग्निकार्ये महोत्सवे सर्वं ममैश्च चरितमुच्चार्य श्राव्यमेव च जानता वापि बलिपूजं तथा कृतं प्रतिच्छिष्याम्यहं प्रत्यावनि होमं तथा कृतं शरत्काले महापूजा क्रियते च वार्षिकी तस्यां ममेत महात्म्यं श्रुत्वा भक्ति समन्वितं सर्वबाधविनिर्मुक्त धनधान्य सुधन मनुष्यपुत्रशादेन भविष्यति न संशय श्रुत्वा ममेत महात्म्यं चताचोत्पत्तय शुभा पराक्रमं च युद्धेषु जायते निर्भयपं रिप संशमयन्ति कल्याण च भवत्यते नन्दति च कुलं पुंसम् आत्म्यं शृणु
नवतां शांति कर्मणि सर्वत्र तदु स्वप्न दर्शने ग्रहपीडासु चोग्रासु मात्म्यं श्रणयान् मम उपसर्गा समं यान्ते ग्रहपीडासु दारुणां दुःस्वप्ना च निर्देष्टासु स्वप्नम् उपजायते बालाग्रह देवतानां बालानां शान्तिकारणं संघातवेदे च निर्णामैतिकारणमुत्तमं दुर्वृत्तनाम शेषाणां बलहानि करम्बरं यरक्षो भूत पिशाचानां पाटनादि वनाशनं सर्वममित महात्म्यं मम सन्निधिकारणं पशुपुष्पार्घ धूपैः सगन्धदीपैस्ततोतमै विप्राणां भोजने वनपक्षैडेरार्निशमन्यैश्च विविधैर्भोगपदान् वर्षरेण प्रतिर्मे क्रियते सास्मिन् सकृत् सुचरित श्रुतमरति पापानि तदारोग्यं प्रयच्छति रक्षां करोति भूतेभ्यो जन्मना कीर्तनं मम युद्धे च चरिते यस्मिन् दुष्टदैत्य निवारणं तस्मिन् वैरिकिं वयं पुंसा न जायते युष्माभिस्तु यास ब्रह्मर्षभिकृता ब्रह्मणा कृतस्तास्तु प्रयच्छन्ति सुमामति अरण्ये प्रान्तरे वापि दावाग्नि परिवारित तस्य बीर्वावृतो शून्यो गृहीतो वापि शत्रुभिः सिंहव्याघ्रनुयाते वा वनि वा वनास्तेभिः राज्ञा कृतेन चाज्ञप्तो वन्दो वन्दो गतोऽपि वा करुणतो वा तेन स्थितपोते महारणमे पतत्सु चापि शास्त्रे संग्रामे वृषदारुणे सर्ववादसु घोरासु वेदनाभ्यर्थितोऽपि वा स्मरत ममे च चरितं नरो मुच्यत सङ्कटात् मम प्रवाद सिंहदस्य वैरिण सदा दूरादेव पलायन्ते स्मरतश्चरितं मम ऋषिरोवाच इत्युक्त्वा सा गवती चण्डिका च नविक्रमा पश्यतामेव देवानां तत्र वादरति यथा देवी देव निरातङ्का सधिकार यथा पुरा यज्ञभागा भुजं सर्वे चक्रुरिणि हतारय दैत्या स देव्या नियते शुम्भे देव रिपयुधि जगद्विध्वंसिनि तस्मिन् मौग्रे तु रविक्रयणि शुम्भे च महावीर्ये चेतपातलमायो एवं भवति देवी सान्निध्यपि पुनः पुनः सम्भूय कुरुते भुवः जगतः परिपालनं तये तन्मोह्यते शैव विश्वं प्रसूयते सा याचित विज्ञानं तुष्टारित्यं प्रयच्छति व्याप्तं तये तत् सकलं ब्रह्माण्डमनुजेश्वर महाकाले महाकाले महामारी स्वरूपया शैवकाले महामारी शैव सृष्टिर्भवत्यजा स्थितिं करोतु भूतानां शैवकाले सनातनी भवकाले निनं शैव लक्ष्मीर्वृत्ति प्रदागिते शैव भावे तथा लक्ष्मीर्विनाशाय उपजायते स्तुता सम्पूजिता पुष्पैर्धूपगन्धादिभिस्तथा ददाति वित्तं पुत्र समतिं धर्मे गतिं शुभां शान्तिकर्मणि सर्वत्र ददातु ग्रहपीडासु जोग्रासु मात्म्यं शृणयान् मम जय श्रीमार्कण्डपुराणे चावणकमनन्तरिमात्मे फलदुष्टिते नाम द्वादशोत्सव श्री जगदम्बार्पणमस्तु बालार्कमञ्जलाभासं चतुर्बाहुं त्रिलोचनं पाशङ्कुशरा भेति धारयन्ति शिवां भजे ॐ ऋषिरोवाच एतत् भूपदेवी मातृदेवं प्रवाच सा देवी यत्सुरु यदेयं धार्यते जगत् विद्या तदैव क्रियते भगवत् विष्णुमायया तया त्वमेष वैश्य न तथैवान्य विवेकिन मोहिता शैव मोम्य सति चापरे तामुपेयि महाराज शरणं परमेश्वरी आराधिता शैव नृणां भोगस्वर्गा पवर्गदा मार्कण्डेयवाच इति तस्य वच श्रुत्वा श्रतः स नराधिप प्रणिवते महावतम्रेशे संसिता वरदं निवेदितो ममते राज्यप्राणेन जगाम सद्यस्तपसे सचवैश्य महामुने सन्दर्शनार्थम् अम्बाय नदीपोलिन सचवैश्यस्तपस्तेभ्य देवी सूक्त वरं जपं तौ तस्मिन् पुलिनो देव्या कृतमूर्ति मयि अरुणा चक्रतुस्तु तस्या पुष्पधूपाग्नितर्पणनिदारो तस्मन्स्को समाहितो ददतुस्तो बलिं चैव निजगात्र श्रीगुक्षितम् एवं सामराधयतिस्त्रिवर्षैर्यथात्मनो परितुष्ट जगदात्रीं प्रत्यक्षं प्राचण्डिका दिव्योवाच यत् प्रार्थते त्वया भूप त्वया च कुलनन्दन मत्तस्तत्प्राप्यतां सर्वं परितुष्टा ददामि तं मार्कण्डेय उवाच ततो ववृणुः राज्यविभ्रंशय जन्मनि अत्रैव च निजं राज्यम् अथ शत्रुं बलं बलात् सोऽपि वैश्यस्ततो ज्ञानम् अवृणीवीणमानसममेतमिति प्राज्ञ सङ्गविच्युतिकारकं दिव्योवाच स्वल्पैरौभैरण्यपते स्वं राज्यं प्राप्स्यते भवान् अमृतस्वं भवान् हत्वा रिपुनः स्खलितं तव तत्र भविष्यति मृतस्व भूय सम्प्राप्य जवदेव द्विषशतसावर्णिको नाम मनोर्भवान् भुवि भविष्यति वैश्यवर्य त्वया यस्य वरस्मत्व विवाञ्छितं तं प्रयच्छामि संसिद्धे तव ज्ञानं भविष्यति मार्कण्डेय उवाच इति दत्त्वा तयोर्देवी यथा विलसितं वरं बहु अन्तर्हिता सद्यो भक्त्यताभ्यमविष्टदा एवं देवरावलं श्रता क्षत्रियर्षभ सूर्यात् जन्म समासाद्य सावरेण भवितमनु एवं देवरावलं श्रता क्षत्रियर्षभ सूर्यात् जन्म समासाद्य सावरेण भवितमनु ओम क्लीं ओम जय जय श्री मार्कण्डेयपुराणे श्रावणिकोनन्तरदेवीमात्म्ये त्रयोदशाध्याय श्री जगदम्बार्पणमस्तु।